ईपीजी पाठशालायां भवतां भवतीनां च स्वागतम्। मम नाम विद्यते महानंद झा। अहं श्रीलालबहादुरशास्त्री राष्ट्रीय संस्कृत विद्यापीठे न्यायवैशेषिक विभागे सहायकाचार्य पदे कार्यं कुर्वन् अस्मि। अहं तावत् न्यायसिद्धान्तमुक्तावल्याः किञ्चित् स्वरूपं प्रस्तौमि। भारतीयं दर्शनं तावत् द्विधा विभक्तं विद्यते, आस्तिकं नास्तिकं च। आस्तिकेषु दर्शनेषु न्याय वैशेषिक सांख्ययोग मीमांसा वेदांत दर्शनानि षड्संख्याकानि सन्ति। एवं नास्तिक दर्शनानि च चार्वाक, जैन, माध्यमिक, योगाचार, सौत्रांतिक, वैभाषिकाख्यानि षड् सन्ति। आस्तिकेषु दर्शनेषु एतद् दर्शनम् अन्यतमं महत्त्वं च विद्यते। ग्रन्थेऽस्मिन् न्यायवैशेषिकोभयदर्शनस्य सिद्धान्ताः निरूपिताः सन्ति। न्यायवैशेषिकदर्शनस्य महत्त्वविषये महान्तः अर्थशास्त्रज्ञाः कौटिल्यमहानुभावाः विद्युद्देशप्रकरणे अर्थशास्त्रे नामके ग्रन्थे इत्थं निगदितवान्। प्रदीपः सर्वविद्यानाम् उपायः सर्वकर्मणाम् आश्रयः सर्वधर्माणां सेयमान्वीक्षिकी मता। प्रस्तुत ग्रन्थस्य रचयिता श्री विश्वनाथ पंचानन भट्टाचार्यः अस्ति। यद्यपि ग्रन्थकारेण पूर्वं कारिकावली एव रचिता, किन्तु राजीव नामके शिष्ये दयां कृत्वा मुक्तावली टीकापि तेनैव विरचिता। यथोक्तं स्वयं ग्रन्थकारेण विश्वनाथेन निजनिर्मितकारिकावलीम् अतिसंक्षिप्तचिरन्तनोक्तिभिः विशदीकर्वाणि कौतुकान् ननु राजीव दयावशं वद। भारतीय दर्शनस्य सिद्धान्तानां ज्ञानं प्राप्तुम् एतद् दर्शनस्य न्यायवैशेषिक दर्शनस्य ज्ञानम् अत्यावश्यकं विद्यते। न्यायवैशेषिक दर्शनस्यापि तत्त्वानि ज्ञातुं न्यायसिद्धान्तमुक्तावल्याः ज्ञानम् अत्यावश्यकं भवति। अस्य ग्रन्थस्य महत्त्वविषये अन्यत् किं ब्रूमः, किन्तु अयं ग्रन्थः अत्यन्तः उपादेयः आदरणीयस्य विद्यते। तत्र सप्तपदार्थानां परिचयः। न्यायसिद्धान्तमुक्तावली नामके ग्रन्थरत्ने विश्वनाथ पंचानन भट्टाचार्य महाशयाः सप्तपदार्थानां सम्यक् प्रकारेण निरूपणं कृतवन्तः सन्ति। श्री विश्वनाथ प्रणीतायां कारिकावल्यां सप्तपदार्थानां विभजनम् इत्थं विद्यते। द्रव्यं गुणस्तथा कर्म, सामान्यं सविशेषकं, समवायस्तथा भावः पदार्थाः सप्त कीर्तिताः। तथा च द्रव्यं गुणः कर्म सामान्यं विशेषः समवायः अभावश्चेति सप्तपदार्थाः सन्ति। प्राचीन निबन्धेषु पदार्थो द्विविधः भावो अभावश्च विद्यते। तथैव अत्रापि कथं न विहितम् इति जिज्ञासायाम् आह। अत्र सप्तमस्य अभावत्वकथनादेव षण्णां भावत्वं प्राप्तं, तेन भावत्वेन पृथगुपन्यासो न कृतः। पदार्थविभाजकश्लोके वारद्वयं तथा पदस्य उल्लेखो विद्यते। तथा कर्म एवं च तथा अभावः। यथा गुणः पृथक् पदार्थः तथैव कर्म अपि पृथक् पदार्थ इति भूषणकारमतं निराकर्तुं तथा पदस्य प्रयोगः। एवमेव तथा भावः इत्यत्रापि मीमांसकानां प्राभाकराणां मते अभावो अधिकरणस्वरूप एवेति मतं खण्डयितुं तथा पदप्रयोगः। अतः यथा समवायः पृथक् पदार्थः तथा अभावोऽपि स्वतन्त्रः पदार्थ इति मन्तव्यः। एतावता सप्त एव पदार्थाः सिद्ध्यन्ति। विश्वनाथ पंचानन भट्टाचार्यः वदति अथ पदार्थान् विभजते। अत्र विपूर्वक भज धात्वर्थश्च स्वसमभिव्याहृत पदार्थतावच्छेदक व्याप्यमिथो विरुद्ध यावद्धर्म प्रकारक ज्ञानानुकूलो व्यापारः। अत्र स्वपदेन विपूर्वक भज धातुः गृह्यते। तत्समभिव्याहृतं पदं पदार्थान् पदं, तस्य अर्थः पदार्थ इति। तत्र विद्यमानो धर्मः पदार्थत्वधर्मः, पदार्थत्वव्याप्यः
मिथो विरुद्धश्च यावद्धर्मः द्रव्यत्व गुणत्वादिधर्मः तादृशधर्मप्रकारकं ज्ञानं द्रव्यगुणकर्मसामान्यविशेषसमवायाभाव इत्याकारकं ज्ञानं तादृशज्ञानानुकूलो व्यापारः लेखनरूपव्यापारः एतादृशव्यापारवान् ग्रन्थकारः विश्वनाथः। पदस्य अर्थाः पदार्थाः इति व्युत्पत्त्या अभिधेयत्वं पदार्थसामान्यलक्षणम् अभिधा च ईश्वरेच्छारूपा इदं पदम् अमुम् अर्थं बोधयतु अस्मात् पदात् अयमर्थो बोधव्यः इत्याकारिका वा। द्रव्यं श्री विश्वनाथ पंचानन भट्टाचार्य विरचिते न्याय सिद्धांत मुक्तावली ग्रंथे नवविधं द्रव्यं विद्यते। क्षित्यप्तेजो मरुद्व्योम कालदिग्देहिनो मनः द्रव्याणि क्षितिः पृथिवी आपो जलानि तेजः वह्निः मरुद्वायुः व्योम आकाशः कालः समयः दिक् दिशा आत्मा मनः एतानि नवद्रव्याणि सन्ति न तु न्यूनातिरिक्तानि। द्रव्यत्वजातिमत्वं द्रव्यस्य लक्षणम् अतः परं गुणः। न्यायसिद्धान्तमुक्तावल्यां 24 संख्याकाः गुणाः निरूपिताः सन्ति। तत्र सूत्रकारेण महर्षिणा कणादेन 17 गुणानां गणना इत्थं प्रकारेण कृता विद्यते। रूपरस गन्धस्पर्शाः संख्यापरिमाणानि पृथक्त्वं संयोगविभागौ परत्वापरत्वे बुद्धयः सुखदुःखेच्छाद्वेषौ प्रयत्नाश्च गुणाः। अत्र च शब्देन गुरुत्व द्रवत्व स्नेह संस्कार धर्माधर्म शब्दाः 7 गृह्यन्ते। ते सर्वे मिलित्वा 24 गुणाः व्यवहृताः। एते सर्वेपि गुणाः कारिकायाम् इत्थं निरूपिताः सन्ति। अथ गुणारूपं रसोगन्धस्ततः परं स्पर्शः संख्या परिमितिः पृथक्त्वं च ततः परं संयोगस्य विभागश्च परत्वं चापरत्वकं बुद्धिः सुखं दुःखमिच्छा द्वेषो यत्नो गुरुत्वकं द्रवत्वं स्नेह संस्कारा वदृष्टं शब्द एव च। कर्म परिगणितेषु 7 पदार्थेषु मध्ये तृतीयोऽयं पदार्थः कर्मत्वजाति प्रत्यक्षसिद्धा। एतत् कर्म 5 विधम्। उत्क्षेपणं ततोपक्षेपणमाकुञ्चनं तथा प्रसारणं च गमनं कर्माण्येतानि 5 च। उत्क्षेपणं नाम ऊर्ध्वदेशसंयोगानुकूलो व्यापारः, अधोदेशसंयोगानुकूलो व्यापारः अपक्षेपणं, शरीर सन्निकृष्टदेशसंयोगानुकूलो व्यापारः आकुञ्चनं, शरीर विप्रकृष्टदेशसंयोगानुकूलो व्यापारः प्रसारणम् एवं च उत्तरदेशसंयोगानुकूलो व्यापारः गमनम्। एतत् 5 कर्माण्यतिरिक्तान्यपि भ्रमणादीनि कर्माणि सन्तीति तेषां गणना कथं न कृता इति प्रश्ने स्वयं ग्रन्थकारः समाधानं करोति। भ्रमणं रेचनं स्यन्दन् ऊर्ध्वज्वलनमेव च तिर्यग्गमनमप्यत्र गमनादेव लभ्यते। कर्मणः लक्षणं तावत् नित्यावृत्ति सत्ता साक्षात् व्याप्य जातिमत्वं द्रव्यत्व गुणत्व सत्तानां व्यावृत्तये लक्षणे नित्यावृत्तित्वपदं निवेशितं। सत्ता साक्षात् व्याप्यत्वलक्षणेन उत्क्षेपणत्वादीनां वारणं लक्षणे यदि जातिपदोपादानं न क्रियते तदा जन्यगुणकर्माण्यतरत्वमादाय अन्यतरे लक्षणगमनात् अतिव्याप्तिः अतः जातिपदोपादानम्। सामान्यं नित्यत्वे सति अनेकसमवेतत्वं सामान्यस्य लक्षणम्। अस्मिन् लक्षणे नित्यत्वं अनेकत्वं समवेतत्वं च पदत्रयं विद्यते। यदि नित्यत्वपदानुपादाने अनेकसमवेतत्वमात्रं सामान्यस्य लक्षणं क्रियते चेत् संयोगस्यापि अनेकसमवेतत्वात् संयोगादो अतिव्याप्तिदोषः भवति। अतः नित्यत्वपदम् अवश्यं देयम्। संयोगस्य नित्यत्वाभावात् तत्र नातिव्याप्तिदोषः। अनेकपदानुपादाने नित्यत्वे सति समवेतत्वं सामान्यलक्षणम् इति सामान्यस्य लक्षणं भवति चेत् गगनपरिमाणे अतिव्याप्तिः। यतो हि गगनपरिमाणं गुणः
स च गुणः गगने समवायसम्बन्धेन तिष्ठति। गगनस्य नित्यत्वात् तद्वृत्तिपरिमाणस्यापि सुतरां नित्यत्वम्। अतः नित्यत्वे सति समवेतत्वम् इति लक्षणं गगनपरिमाणे गच्छति। तथा च अतिव्याप्ति दोषः एतद्दोष परिहारार्थं लक्षणे अनेक पदमुपात्तम्। गगनपरिमाणस्य एकत्वात् तत्र अतिव्याप्ति दोष परिहारो भवति। एवमेव नित्यत्वे सति अनेकवृत्तित्वं यदि सामान्यस्य लक्षणं क्रियते तदा अत्यन्ताभावे अतिव्याप्तिदोषः भवति। तदर्थं वृत्तित्वसामान्यं विहाय समवेतत्वम् उक्तम्। इदञ्च सामान्यं द्विविधं तथा चोक्तं कारिकावल्यां। सामान्यं द्विविधं प्रोक्तं परं च परमेव च द्रव्यादित्रिक्वृत्तिस्तु सत्ता परतयोच्यते। परभिन्ना च या जातिः सैवा परतयोच्यते। द्रव्यत्वादिकजातिस्तु परा परतयोच्यते। व्यापकत्वात् परापि स्यात् व्याप्यत्वादपरापि च। सामान्यं जातिश्च समानार्थकः। यत्र एक एव व्यक्तिः तत्र जातिः न स्वीक्रियते। जातिबाधकाश्च षड् सन्ति। तथा चोक्तं द्रव्यकिरणावल्यां। व्यक्तेरभेदस्तुल्यत्वं संकरोत्थानवस्थितिः रूपहानिरसम्बन्धो जातिबाधकसंग्रहः। तत्र व्यक्तेरभेदः स्वाश्रयनिष्ठ एकत्वावच्छिन्न प्रतियोगिताक भेदवद्वृत्तित्वाभाववत्वं स्वस्य जातित्वे बाधकम्। एतावता आकाशत्वं न जातिः। तुल्यत्वं तुल्यव्यक्तिवृत्तित्वम् अन्यूनानतिरिक्तव्यक्तिकत्वं वा स्वभिन्नजात्याश्रयव्यक्तिनिष्ठ संख्या न्यूनानतिरिक्तसंख्याकव्यक्तिकत्वम् इति। इदं हि कलशत्वस्य जातित्वे बाधकम्। संकरः परस्परात्यन्ताभावसमानाधिकरणयोः एकत्र समावेशः संकरः। एतादृशसाङ्कर्यं भूतत्वमूर्तत्वयोः जातित्वबाधकम्। अनवस्था अप्रामाणिककल्पना समाप्त्यभावः अनवस्था। यथा सकलजातिषु एकं जातित्वं तदाश्रयजातिषु च पुनर्वैजात्यम्। अतः जातित्वं न जातिः। रूपहानिः विशेषाणां स्वरूपस्य हानिः रूपहानिः। परमाणुगत परस्पर व्यावर्तकत्व हानि द्वारा हानिः। अयं हि विशेषत्वस्य जातिबाधकः। असम्बन्धः प्रतियोगितानुयोगितान्यतररूपेण समवायाभावः। अयं हि समवायाभावयोः जातिबाधकः। विशेषः सप्तपदार्थेषु मध्ये विशेषपदार्थः अन्यतमः। कारिकावल्यां विश्वनाथः वदति अन्त्यो नित्यद्रव्यवृत्तिर्विशेषः परिकीर्तितः। नित्यद्रव्यवृत्तयो व्यावर्तकाः विशेषाः। नित्यद्रव्याणि च पृथिवी जल तेज वायु परमाणवः आकाशकालदिगात्ममनांसि च। तेषु वर्तमानाः असंख्याकाः विशेषाः भवन्ति। घटादीनां दणुकपर्यन्तानां तत्तदवयवभेदात् परस्परं भेदः। परमाणूनां परस्परभेदको विशेष एव। स च विशेषः स्वत एव व्यावृत्तः। तेन तत्र विशेषान्तरापेक्षा नास्ति। विशेषस्य लक्षणं तु सामान्यरहितत्वे सति सामान्यभिन्नत्वे सति समवेतत्वं। समवायः नित्यत्वे सति सम्बन्धत्वं समवायस्य लक्षणं। यदि सम्बन्धत्वमात्रं लक्षणं तदा संयोगादौ अतिव्याप्तिः। अतः नित्यत्वम् उक्तम्। नित्यत्वमात्रोक्तौ च आकाशादौ भवति अतिव्याप्तिः। अतः सम्बन्धपदमुपात्तम्। अयञ्च सम्बन्धः कुत्र भवतीति जिज्ञासायाम् आह विश्वनाथः कारिकावल्यां। घटादीनां कपालादौ द्रव्येषु गुणकर्मणोः तेषु जातेश्च सम्बन्धः समवायः प्रकीर्तितः। अवयवावयविनोः जातिव्यक्त्योः गुणगुणिनोः क्रियाक्रियावतोः
नित्यद्रव्यविशेषयोश्च यः सम्बन्धः स समवायः अनुमानप्रमाणेन समवायस्य सिद्धिः भवति। यथा गुणक्रियादिविशिष्टबुद्धेः विशेषणविशेष्यसम्बन्धविषया विशिष्टबुद्धित्वात् दण्डी पुरुष इति विशिष्टबुद्धिवत्। दण्डी पुरुषः इत्यत्र दण्डः विशेषणं पुरुषश्च विशेष्यः तयोः सम्बन्धः अवश्यमेव स्वीकार्यः। दण्डपुरुषयोः द्रव्यत्वात् उभयोर्मध्ये संयोगः सम्बन्धः यथा भवति तथैव रक्तो दण्डः इति विशिष्टबुद्धौ रक्तः विशेषणं घट इति विशेष्यः। उभयोः कश्चित् सम्बन्धः अवश्यं स्वीकरणीयतया तत्र संयोगादिसम्बन्धः नैव सम्भवति, किञ्च गुणगुणिनोः समवायात् समवाय एव सम्बन्धः तत्र स्वीकार्यो भवति। एवं प्रकारेण तत्र समवायस्य सिद्धिः भवति। अभावः अभावस्य लक्षणं भवति भावभिन्नत्वम् अभावस्य लक्षणं स चाभावो द्विविधः संसर्गाभावः अन्योन्याभावश्च। विश्वनाथः कारिकायां वदति अभावस्तु द्विधा संसर्गान्योन्याभावभेदतः प्रागभावस्तथा ध्वंसोऽप्यन्ताभाव एव च एवं त्रैविध्यमापन्नः संसर्गाभाव इष्यते। नै पदेन यस्य प्रतीतिर्जायते तस्याः प्रतीतेः विषयः अभावो भवति। सैवाभावो द्विविधः तत्र प्रथमः संसर्गाभावः संसर्गश्च अन्योन्यं च इति संसर्गान्योन्यौ संसर्गान्योन्यौ च तौ अभावौ संसर्गान्योन्याभावौ तयोरभावः संसर्गान्योन्याभावः स चासौ भेदः तस्मात् संसर्गान्योन्याभावभेदतः। स च संसर्गाभावः त्रिविधः प्रागभावः प्रध्वंसाभावः अत्यन्ताभावश्च। अन्योन्याभावस्य न कोऽपि भेदः अन्योन्याभावः एक एव स च नित्यः। प्रागभावः विनाशित्वे सति अभावत्वं प्रागभावस्य लक्षणम् अत्यन्ताभावादौ अतिव्याप्तिवारणाय विनाशित्वपदम् उपात्तम्। प्रध्वंसाभावः जन्यत्वे सति अभावत्वं ध्वंसाभावस्य लक्षणम् अत्र यदि जन्यत्वपदोपादानं न क्रियते तदा अत्यन्ताभावेपि लक्षणगमनात् भवति अतिव्याप्तिः। अतः जन्यत्वपदोपादानम् अत्यन्ताभावस्य नित्यत्वात् तत्र नातिव्याप्तिः। एवमेव घटादौ अतिव्याप्तिवारणाय अभावत्वपदम्। अत्यन्ताभावः नित्यत्वे सति संसर्गाभावत्वम् अत्यन्ताभावत्वं। नित्यत्वं नाम प्रागभावप्रतियोगित्वे सति ध्वंसाप्रतियोगित्वं। संसर्गाभावत्वं नाम अन्योन्याभाव भिन्नाभावत्वम्। एवं च प्रागभावप्रतियोगित्वे सति ध्वंसाप्रतियोगित्वे सति अन्योन्याभाव भिन्नत्वे सति अभावत्वम् अत्यन्ताभावस्य लक्षणम्। ध्वंसे अतिव्याप्तिवारणाय प्रागभावप्रतियोगित्वं प्रागभावे अतिव्याप्तिवारणाय ध्वंसाप्रतियोगित्वम् अन्योन्याभावे अतिव्याप्तिवारणाय अन्योन्याभावभिन्नत्वं घटादौ अतिव्याप्तिवारणाय च अभावत्वम् इति विशेषणं विद्यते। अन्योन्याभावः तादात्म्यसम्बन्धावच्छिन्नप्रतियोगिताकाभावत्वम् अन्योन्याभावस्य लक्षणं। तादात्म्यसम्बन्धेन किमपि वस्तु स्वस्मिन्नेव भवति यथा घटः तादात्म्यसम्बन्धेन घटे एव तिष्ठति न तु कपालादौ। शक्तिसादृश्ययोः पदार्थान्तरत्वं ये स्वीकुर्वन्ति तेषां मतं कथं खण्डितं भवति इति अत्र प्रस्तूयते। वैशेषिकदर्शने द्रव्यादि सप्तपदार्थाः प्रसिद्धाः सन्ति। मीमांसकाः प्राभाकराः शक्तेः अतिरिक्तपदार्थत्वं स्वीकुर्वन्ति। मुक्तावल्यां शक्तिसादृश्ययोः पदार्थान्तरत्वं साधयन् वदति ननु कथम् एत एव पदार्थाः शक्तिसादृश्यादीनामप्यतिरिक्तपदार्थत्वात्
चंद्रकांतमणिविशिष्टेन वह्निना दाहो न जायते तथा च वह्निसत्त्वेऽपि दाहाजननात् अन्वयव्यभिचारात् वह्नेः न वह्नित्वेन दाहकारणत्वम् अतः वह्नित्वं न दाहकारणतावच्छेदकम्। वह्निवैशिष्ट्यशून्येन वह्निना च दाहः उत्पद्यते तथा च वह्नेः कारणत्वात् वह्नित्वस्य च कारणतावच्छेदकत्वात् तत्र वह्नौ कारणतावच्छेदकः कश्चित् धर्मः अभ्युपगन्तव्यः स च धर्मः शक्तिरूप एव। शक्तिसत्त्वे दाहसत्त्वं शक्त्यभावे दाहाभावः इत्यन्वयव्यतिरेकसत्त्वात्। अत्र जिज्ञासा भवति, वह्नौ यदि दाहानुकूला शक्तिः विद्यते तदा चंद्रकांतमणिसत्त्वे दाहः कथं न जायते? अत्रोच्यते चंद्रकांतमण्यादिना वह्नौ दाहानुकूला शक्तिर्नाश्यते तथा च मण्यादि समवधानकाले शक्तेर्नाशेन कारणतावच्छेदकविशिष्ट कारणाभावात् दाहो न जायते। चंद्रकांतमणेः शक्तिप्रतिबंधकत्वे उत्तेजक सूर्यकांतमणिसत्त्वे शक्तेः अनाशेन अन्वयव्यभिचारात् इति नाशंकनीयम्। उत्तेजकेन सूर्यकांतमणिना वह्नौ दाहानुकूला शक्तिः जन्यते। चंद्रकांतमणेः प्रतिबंधकसत्त्वेऽपि उत्तेजकमणिबलात् दाहानुकूला शक्तिः उत्पद्यते। अतः उत्तेजकाभावविशिष्ट चंद्रकांतमणेः प्रतिबंधकत्वं स्वीकरणीयम्। एवं प्रकारेण शक्तिः अतिरिक्तः पदार्थ इति स्वीकरणीयः। शक्तिः यथा अतिरिक्तः पदार्थः तथैव सर्ववादिमतसिद्धः सादृश्योऽपि अतिरिक्त एव। तस्य द्रव्यादि षट्पदार्थे न अंतर्भावः भावत्वेन प्रतीयमानत्वात्। नाभावे अंतर्भावः इति पूर्वपक्षिणाम् आशयः। अत्र नैयायिकः समाधानं करोति। शक्तिः न अतिरिक्तः पदार्थः। शक्तेः अतिरिक्तकल्पनां नास्यनाशकभावकल्पनां च अपेक्ष्य लाघवात् दाहत्वावच्छिन्नं प्रति मण्यभावविशिष्ट वह्नित्वेन कारणत्वस्वीकारे दाहापत्तिवारणं संभवति। अतः शक्तिः पृथक्तया नाङ्गीकर्तव्यः। मण्यभावादेरित्यत्र आदिपदेन मंत्राभावस्य औषध्यभावस्य च ग्रहणं कर्तव्यम्। अनेनैव सामञ्जस्ये वह्नौ असंख्याकाः दाहानुकूलाः शक्तयः तासां प्रागभावाः ध्वंसाश्च कल्पने महद्गौरवं स्यात्। उत्तेजके सति प्रतिबंधक सद्भावेपि कथं दाहः इति प्रश्ने तत्र उत्तेजकाभाव विशिष्ट मण्यभावस्य कारणत्वं स्वीकरणीयम्। एवमेव सादृश्यमपि न पदार्थान्तरं किन्तु तद्भिन्नत्वे सति तद्गत भूयो धर्मवत्वं। यथा चंद्रभिन्नत्वे सति चंद्रगताह्लादकत्वादिमत्वं मुखे चंद्रसादृश्यम्। अधुना न्यायदर्शनसम्मतानां षोडशपदार्थानां सामान्यपरिचयः अत्र प्रस्तूयते। महर्षिणा गौतमेन न्यायसूत्रे षोडशपदार्थानां गणना कृता विद्यते। ते च प्रमाणप्रमेयसंशयप्रयोजन दृष्टान्तसिद्धान्तावयव तर्कनिर्णयवादजल्पवितण्डा हेत्वाभासच्छल जातिनिग्रहस्थानानां तत्त्वज्ञानान्यश्रेयसाधिगमः इति महर्षिगौतमस्य आदिमं सूत्रम्। संक्षेपतः सर्वेषां पदार्थानां परिचयः प्रस्तूयते। प्रमाणं प्रमाकरणं प्रमाणम् इति प्रमाणसामान्यलक्षणं। तच्च प्रमाणं चतुर्विधं प्रत्यक्षम् अनुमानम् उपमानं शब्दश्च। प्रमा च यथार्थानुभवरूपा सा च प्रमा चतुर्विधा प्रत्यक्षानुमित्युपमिति शाब्दरूपा। ज्ञानाकरणकं ज्ञानं प्रत्यक्षम् इंद्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् अनुमितिकरणम् अनुमानम् उपमितिकरणम् उपमानं शाब्दबोधकारणञ्च शब्दः। प्रमेयः प्रमाविषयीभूतोऽर्थः प्रमेयः स च प्रमेयः द्वादशविधः
आत्मा शरीरम इंद्रियम अर्थः बुद्धिः मनः प्रवृत्तिः दोषः प्रेत्यभावः फलं दुःखम अपवर्गश्च। संशयः एकस्मिन् धर्मिणि नानाधर्मवैशिष्ट्यावगाहि ज्ञानं संशयः यथा एकस्मिन्नेव पुरोवर्तिनि द्रव्ये अयं स्थाणोर्वा पुरुषो वेति संशयः जायते। प्रयोजनं यमर्थमधिकृत्य प्रवर्तते तत्प्रयोजनं तच्च सुखप्राप्तिः दुःखनाशरूपम्। दृष्टान्तः लौकिकपरीक्षकाणां यस्मिन्नर्थे बुद्धिसाम्यं सदृष्टान्तः सद्विविधः साधर्म्यदृष्टान्तः वैधर्म्यदृष्टान्तश्च। सिद्धान्तः प्रामाणिकत्वेन अभ्युपगतोऽर्थः सिद्धान्तः स चतुर्विधः सर्वतंत्र प्रतितंत्र अधिकरणाभ्युपगमसिद्धान्तश्च। अवयवः अनुमानवाक्यस्य एकदेशाः अवयवाः भवन्ति। अवयवस्य पंचभेदाः न्यायशास्त्रे वर्णिताः सन्ति। प्रतिज्ञाहेतूदाहरणोपनय निगमनान्यवयवः। तर्कः अभिज्ञाततत्त्वेऽर्थे कारणोपपत्तिस्तत्त्वज्ञानार्थम् ऊहः तर्कः। अयं तर्कः प्रमाणानाम् अनुग्राहको भवति। निर्णयः निश्चयात्मकज्ञानं निर्णयः। सूत्रकारः निर्णयस्य लक्षणं प्रस्तौति विमृश्य पक्षप्रतिपक्षाभ्याम् अर्थावधारणं निर्णयः। वादः तत्त्वबुभुत्सोः कथा वादः। अयं कथायाः अन्यतमः भेदः। प्रमाणतर्क साधनोपालम्भः सिद्धान्ताविरुद्धः पंचावयवोपपन्नः पक्षप्रतिपक्षपरिग्रहो वादः इति सूत्रकाराभिमतं वादलक्षणम्। जल्पः अयमपि कथायाः भेदविशेषः। अथ अत्र हेत्वाभासादीनां प्रयोगः विजयप्राप्त्यर्थं भवति। सूत्रकारः गौतमः एतल्लक्षणं निगदति। यथोक्तोपपन्नः छलजातिनिग्रहस्थान साधनोपालम्भो जल्पः वितण्डा स्वपक्षस्थापनाहीनो वितण्डा। स्वपक्षस्थापनां विना यः केवलं परोक्ते दूषणं सम्पादयति सः वैतण्डिकः। हेत्वाभासः महामहोपाध्यायः उपाध्यायो गङ्गेशः वदति अथ हेत्वाभासास्तत्त्वनिर्णयविजयप्रयोजकत्वात् निरूप्यन्ते। शास्त्रार्थादौ हेत्वाभासस्य प्रयोगः बहुलतया भवति। अस्य पंचभेदाः सन्ति। सव्यभिचारविरुद्ध प्रकरणसम साध्यसम कालातीता हेत्वाभासाः। छलम् अभिप्रायान्तरेण प्रयुक्तस्य शब्दस्य अर्थान्तरं परिकल्प्य दूषणाभिधानं छलम्। सूत्रकारोऽपि तथैव प्रतिपादयति। वचनविघातोऽर्थ विकल्पोपपत्त्यात् छलम्। एतच्छलं त्रिविधं वाक्छलं सामान्यच्छलम् उपचारच्छलं चेति। जातिः असदुत्तरं जातिः। इयं जातिः उत्कर्षसमापकर्षसमाधिभेदेन अनेकविधा विद्यन्ते। धर्म कीर्तिरचिते वादन्याय नामके ग्रन्थे जाति विषये वर्णनम् अस्ति। धर्मकीर्तिः वदति तत्त्वरक्षणार्थं सद्भिरुपहर्तव्यमेव छलादिविजिगीषुभिः इति चेत् नखचपेट शस्त्रप्रहार दीपनादिभिरपीति वक्तव्यं। तस्मात् न ज्यायान् अयं तत्त्वरक्षणोपायः। जैनाचार्यः हेमचन्द्रोऽपि वदति मयिबम् असदुत्तरैः परप्रतिक्षेपस्य कर्तुम् अयुक्तत्वात् न हि अन्यायेन जयं यशो वा महात्मानः समीहन्ते। निग्रहस्थानं पराजयहेतुः निग्रहस्थानम्। अस्यापि न्यूनाधिक अपसिद्धान्तादिभेदेन अनेकभेदाः सन्ति। गौतममहर्षिः निग्रहस्थानस्य लक्षणं प्रोवाच। विप्रतिपत्ति रप्रतिपत्तिश्च निग्रहस्थानम्। प्रत्येकस्य पदार्थस्य विवेचने महान् कालः अपेक्षितः भवति।
अतः अत्र नामोल्लेखपूर्वकं तेषां सामान्यपरिचयः लक्षणञ्च मया प्रस्तुतम्। अधुना षोडशपदार्थानां सप्तपदार्थेषु कथं समावेशः सम्भवति, कथं च तेषां पदार्थानां सप्तसु पदार्थेषु अन्तर्भावः इति अत्र प्रस्तूयते। प्रमाणादि षोडशपदार्थानां द्रव्यादि सप्तपदार्थे एव समावेशात् न्यायवैशेषिकोभय शास्त्रसम्मत सप्तपदार्थाः एव सन्ति इति प्रशस्तपादभाष्ये चर्चा विद्यते। षोडशपदार्थानां कथं सप्तपदार्थे अन्तर्भावो जायते इति जिज्ञासायां शास्त्रकारो वदति। प्रमाणस्य इन्द्रियादेर्द्रव्ये व्याप्तिज्ञानादेर्गुणे प्रमेयस्य आत्मशरीरेन्द्रियस्य द्रव्ये अर्थस्य गुणे बुद्धेर्गुणे मनसो द्रव्ये प्रवृत्तेर्गुणे दोषाणां गुणे मृत्वा भावः जननं चरम प्राण शरीर संयोगध्वंसः मरणम् आद्य शरीर संयोगः जननं मरणस्य ध्वंसे जननस्य संयोग नामके गुणे फलस्य गुणे दुःखस्य गुणे आत्यन्तिक दुःखध्वंसो मोक्षः दुःखानि तावत् शरीरं षड् इन्द्रियाणि षड् विषयाः षड् बुद्धयः सुखं दुःखं चेति एकविंशतिः तादृशमोक्षस्य ध्वंसे संशयस्य ज्ञाने प्रयोजनस्य द्रव्ये दृष्टान्तस्य द्रव्ये सिद्धान्तस्य द्रव्ये अवयव तर्क निर्णयस्य च ज्ञानात्मके गुणे वादजल्प वितण्डायाः गुणे हेत्वाभासस्य द्रव्ये छलस्य गुणे जातेर्गुणे निग्रहस्थानानां च द्रव्यादिष्वन्तर्भावः भवति। अधुना पृथिव्यादिद्रव्याणां सामान्यपरिचयः प्रस्तूयते। न्यायसिद्धान्तमुक्तावल्यां पृथिव्यादि नवद्रव्याणि सन्ति तथा च क्षत्यप्तेजो मरुद्व्योम कालदिग्देहिनो मनः द्रव्याणि। तत्र प्रथमक्रमे आगच्छति पृथिवी नामकं द्रव्यम्। पृथिव्याः स्वरूपं ग्रन्थकारः वदति गन्धसमवायिकारणत्वं पृथिव्याः लक्षणं। गन्धः गुणः भवति एवं च पृथिवी द्रव्यं। गन्धः गुणः पृथिव्यां समवायसम्बन्धेन तिष्ठति। कथं? गुणगुणिनोः समवायः। एतावता गन्धसमानाधिकरण द्रव्यत्वव्याप्यजातिमत्वं पृथिव्याः इति सामान्यलक्षणं तत्र निष्पन्नं भवति। अतः परं जलं शीतस्पर्शवत्य आपः इति तर्कसंग्रहकाराः भट्टपादाः वदन्ति। शीतस्पर्श नामकः गुणः जले विद्यते, अतः शीतस्पर्शजनकतावच्छेदकं जलत्वं तच्च जलत्वं जातिः तज्जातिमत् जलं भवति। पृथिवी जल अनन्तरं तेजः उष्णस्पर्शवत् तेजः। यत्र उष्णस्पर्शः भवति तत् तेजपदवाच्यं। वायोः स्वरूपं वायोः स्पर्शः भवति किन्तु स च स्पर्शः अनुष्णशीतस्पर्शः। शब्दगुणकम् आकाशम् इति आकाशस्य लक्षणं भवति। शब्दनामकः गुणः आकाशे समवायसम्बन्धेन तिष्ठति। एतावता कालखात्मदिशां सर्वगतत्वं साधर्म्यम् अपि भवति। सर्वगतत्वम् आकाशे काले दिशि च आत्मनि च भवति। अतः कालः जन्यानां जनकः कालः जगताम् आश्रयो मतः। काले न कोऽपि विशेषगुणः तिष्ठति। तत्र संख्या परिमाण पृथक् संयोग विभागः इति पंच सामान्य गुणाः काल द्रव्यानन्तरं दिक् प्राच्यादिव्यवहार हेतुर्दिक् सा च दिशा एक एव नित्या भवति विभु अपि भवति किन्तु उपाधिभेदेन सा दिक् चतुर्विधा भवति प्राची अवाची प्रतीची उदीची च।
आत्मनः स्वरूपविषये ग्रन्थकारः वदति ज्ञानाधिकरणम् आत्मा। ज्ञानं समवायसम्बन्धेन आत्मनि तिष्ठति, अतः ज्ञानस्य कारणम् आत्मा एव भवति। तच्च कारणं समवायिकारणं भवति। आत्मनि 14 गुणाः भवन्ति। एवमेव मनसः किं लक्षणम् इति जिज्ञासायां ग्रन्थकारः वदति परमाणुरूपं भवति, नित्यं भवति, एवं च षड्सङ्ख्याकाः गुणाः तत्र भवन्ति। साकल्येन एका कारिका उच्यते वायोर्नवैकादश तेजसो गुणाः जलक्षितिप्राणभृतां 14 दिक्कालयोः 5 षडेव चाम्बरे महेश्वरेष्टौ मनसस्तथैव च। एतावता सामान्यतया पृथिव्यादीनां नवानां द्रव्याणां सामान्यपरिचयः अत्र मया प्रस्तुतः। अहं हृदयेन भवतां सर्वेषां धन्यवादं प्रकाश्य अहम् अत्रैव विरमामि। धन्यवादः। EPG पाठशालायां भवतीनां च सर्वेषां सर्वासां स्वागतम्। मम नाम महानंद झा। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे न्यायवैशेषिक विभागे सहायकाचार्यपदे कार्यरतोऽस्मि। अद्यतन पाठस्य विषयः विद्यते न्यायसिद्धान्तमुक्तावल्याः जल तेजो वायुवाकाशादीनां द्रव्याणां परीक्षणं समीक्षणं तेषां द्रव्याणां यथाक्रमं वर्णनं च। सामान्यतः दर्शनस्य धाराद्वयं विद्यते। एका धारा प्राचीना, अपरा च नवीना धारा विद्यते। प्राचीननैयायिकानां मते द्रव्याणां संख्या 7 सन्ति। तानि च द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्म मनांसि। नवीना च धारा नव्यनैयायिकानां तेषां मते 16 पदार्थाः सन्ति। ते च पदार्थाः प्रमाणप्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्तावयव तर्क निर्णय वाद जल्प वितंडा हेत्वाभासच्छल जाति निग्रह स्थानानाम् एतेषां 16 पदार्थानां गणना विद्यते। किन्तु नव्यनैयायिकानाम् अभिमतं यद् द्रव्यं विद्यते तेषामपि द्रव्याणां पदार्थानां 7 पदार्थेषु एव अन्तर्भावः भवति। तथा चोक्तं मुक्तावल्याम् एते च पदार्थाः वैशेषिके नये प्रसिद्धाः नैयायिकानामपि अविरुद्धाः। महर्षि गौतमेनापि स्वसूत्रे क्वचित् 7 पदार्थाः संकीर्तिताः सन्ति। यथा द्रव्यगुण धर्म भेदाच्चोपलब्धिनियमः, न कर्मानित्यत्वात् समान प्रसवात्मिका जातिः, अनेक द्रव्य समवायात् रूप विशेषाच्च रूपोपलब्धिः, न अभाव प्रामाण्यं प्रमेया सिद्धेः इत्यादीनि सूत्राणि तत्तत् द्रव्य गुण रूपाणि नामोल्लेखपूर्वकं तैः परिगणितान्यपि सन्ति। केचन दार्शनिकाः सुवर्णस्य पार्थिवत्वम् एव स्वीकुर्वन्ति, किन्तु तत्र तेषां तर्काः अपि विवेचनयोग्याः सन्ति। किन्तु सुवर्णस्य यथा तेजसी एव अन्तर्भावः भवति इति सर्वोऽपि विषयाः अस्मिन् प्रघट्टके अस्मिन् प्रकरणे समावेशिताः सन्ति। सप्रमाणं पार्थिवत्वनिराकरणपूर्वकं तैजसत्वव्यवस्थापनम् अपि प्रकरणेऽस्मिन् विद्यते। एवमेव आकाशप्रकरणे कथं श्रोत्रस्य आकाशत्वम् इति सम्यक्तया
अत्र निरूपितो विद्यते। तत्र प्रथमं जललक्षणं जलत्वजातिसिद्धिश्च कया रीत्या भवति इति अत्र विवेचनं मया प्रस्तूयते। शुक्लरूपवत्वं शीतस्पर्शवत्वं मधुररसवत्वं जलस्य लक्षणम् उक्तञ्च कारिकायां विश्वनाथभट्टाचार्येण वर्णः शुक्लो रसस्पर्शौ जले मधुरशीतलौ स्नेहस्तत्र द्रवत्वं तु सांसिद्धिकमुदाहृतम्। तथा च अभास्वर शुक्लमात्ररूपवत्वं मधुरमात्ररसवत्वं शीतमात्रस्पर्शवत्वं स्नेहवत्वं सांसिद्धिकद्रवत्वत्वं चेति जलस्य लक्षणानि सन्ति। स्नेहसमवायिकारणतावच्छेदकतया जलत्वजातिः सिद्ध्यति। अनुमानप्रकारश्च इत्थं समवायसम्बन्धावच्छिन्न स्नेहत्वावच्छिन्न स्नेहनिष्ठ कार्यता निरूपिता या तादात्म्यसम्बन्धावच्छिन्ना जलनिष्ठा कारणता सा किंचित् धर्मावच्छिन्ना कारणतात्वात् घटनिष्ठ कार्यता निरूपित कपालनिष्ठ कारणतावत्। जलनिष्ठ समवायी कारणतायाः अवच्छेदको यः कश्चित् धर्मः स जलत्वजातिरूपः। अत्र एका जिज्ञासा भवति यत् नित्यानित्यभेदेन जलं द्विविधं विद्यते। नित्यभूते परमाणौ अपि स्नेहः नित्य एव भवति। तर्हि परमाणुवृत्तिस्नेहस्य नित्यस्य कार्यत्वाभावात् स्नेहत्वस्य कार्यतावच्छेदकत्वं कथं स्यात्? मुक्तावल्यां तस्य समाधानं विद्यते। यद्यपि स्नेहत्वं नित्यानित्यवृत्तितया न कार्यतावच्छेदकं तथापि जन्यस्नेहत्वं कार्यतावच्छेदकं बोध्यम्। अनेन जन्यजलत्वं सिद्ध्यति। जन्यजलत्वजातिसिद्धावपि नित्यजले परमाणौ जलत्वजातिः कथं सिद्ध्येत्? यतो हि जलपरमाणौ जन्यस्नेहात्मककार्याभावात्। जन्यस्नेहकारणतायाः परमाणौ असत्त्वे तदवच्छेदकतया सिद्धस्य जन्यजलत्वस्यापि परमाणौ सिद्धिर्न स्यात्। अत्र एवं वदति यथा अरण्यस्थदण्डादौ फलानुपधायकेपि घटकारणतावच्छेदकतया दण्डत्वजातिः तथा स्नेहानुपधायकपरमाणावपि जलत्वजातिसिद्धिः भविष्यतीत्यतः तस्य च नित्यस्य स्वरूपयोग्यत्वे फलावश्यं भावनियमात् इति चेत् न। जन्यस्नेहजनकतावच्छेदकतया जन्यजलत्वजातिसिद्धौ तदवच्छिन्नजनकतावच्छेदकतया जलत्वजातिसिद्धेः। तथा च अनुमानं समवायसम्बन्धावच्छिन्न जन्यजलत्वावच्छिन्न जन्यजलनिष्ठकार्यतानिरूपित तादात्म्यसम्बन्धावच्छिन्न परमाणुवादिसाधारण जलनिष्ठा कारणता किंचित् धर्मावच्छिन्ना कारणतात्वात् घटनिष्ठ कार्यता निरूपित कपालनिष्ठ कारणतावत्। अनेन अनुमानेन परमाणुजले जलत्वं सिद्ध्यति। इदानीं जलस्य भेदाः। जलं द्विविधं नित्यम् अनित्यञ्च। नित्यं परमाणुरूपम् अनित्यं कार्यरूपम्। अनित्यजलमपि त्रिविधं शरीरेन्द्रियविषयभेदात्। शरीरं वरुणलोके प्रसिद्धम्। इन्द्रियं रसग्राहकं रसनाग्रवर्ती विषयः सरित्समुद्रादिः। तथैवोक्तं कारिकायां विश्वनाथेन नित्यतादि प्रथमवत् किन्तु देहमयो निजम् इन्द्रियं रसनं सिन्धु हिमादिर्विषयो मतः। प्रथमवत् अर्थात् पृथिव्या इव जलस्य शरीरम् अयोनिजमेव भवति। अत्र एवकारेण योनिजशरीरं कदापि न भवति इति बोध्यते। जलस्य गुणाः। गुणाश्रयत्वं द्रव्यलक्षणं। जलं तावत् द्रव्यमेव। जलेपि 14 गुणाः समवायसम्बन्धेन तिष्ठन्ति। ते च गुणाः रूपं रसः स्पर्शः संख्या परिमाणं पृथक्त्वं संयोगः विभागः परत्वम् अपरत्वं
गुरुत्वं द्रवत्वं स्नेहः वेगश्च तथा चोक्तं स्पर्शादयोष्टौ वेगश्च गुरुत्वं च द्रवत्वकं रूपं रसस्तथा स्नेहो वारिण्येति चतुर्दश। जलस्य साधर्म्यं किम्? अत्रोच्यते समानो धर्मो येषां ते सधर्माणः तस्य भावः साधर्म्यं। जलस्य परत्वाश्रयत्वम् अपरत्वाश्रयत्वं मूर्तत्वाश्रयत्वं क्रियाश्रयत्वं वेगाश्रयत्वं भूतत्वं स्पर्शवत्वं द्रव्यारंभकत्वं रूपवत्वं द्रवत्वत्वं प्रत्यक्षविषयत्वं गुरुत्वत्वं रसवत्वं विशेषगुणवत्वं च साधर्म्यं तथा चोक्तं विश्वनाथेन कारिकावल्यां। क्षितिर्जलं तथा तेजः पवनो मन एव च परापरत्वमूर्तत्वक्रियावेगाश्रयामि। क्षित्यादि पंचभूतानि चत्वारि स्पर्शवन्ति। इत्येवं प्रकारेण जलस्य साधर्म्यं वर्णितं विद्यते। जले शुक्लमाधुर्यसिद्धेः। जले मधुरशीतलौ इति कारिकायाम् आह विश्वनाथेन। शुक्लरूपमेव जलस्य इति दर्शयितुम् उक्तं वर्णः शुक्लः। शुक्लरूपवत्वं न जलस्य लक्षणं। यदि शुक्लरूपवत्वं लक्षणं स्यात् तदा पृथिव्यां भवति अतिव्याप्तिः। नैमित्तिकद्रवत्ववद्वृत्ति रूपवद्वृत्ति द्रव्यत्वसाक्षाद्व्याप्यजातिमत्वम् अभास्वर शुक्लेतर रूपासमानाधिकरण रूपवद्वृत्ति द्रव्यत्वसाक्षाद्व्याप्यजातिमत्वं वा लक्षणविधाने पृथिव्यादौ नातिव्याप्तिः। जले मधुर एव रसः शीत एव स्पर्शः। तिक्तरसवद्वृत्ति मधुरवद्वृत्ति द्रव्यत्वसाक्षाद्व्याप्यजातिमत्वं तदर्थः। शीतेतर स्पर्शवद्वृत्ति स्पर्शवद्वृत्ति द्रव्यत्वसाक्षाद्व्याप्यजातिमत्वं शीत एव स्पर्शः इत्यस्य अर्थः। अत्रेयं जिज्ञासा जायते यत् जले शुक्लरूपवत्वम् एव इति कथं सम्भवति? कालिन्दी जलादौ नीलिमोपलब्धेः। एतावता जलं नीलम् इति प्रतीतिः कथं जायते? एवं प्रश्ने सति समाधानं करोति ग्रन्थकारः। जले नीलरूपवत्ता प्रतीतिः भ्रमात्मिका विद्यते। नीलजनकतावच्छेदिकायाः पृथिवीत्वजातेः अभावात् जले नीलरूपा संभवात्। कालिन्दी जले नीलत्वप्रतीतिस्तु आश्रयोपाधिकी। तथा च समवायेन नीलरूपा भाववती जले समवायेन नीलरूपवज्जलम् इति प्रतीतिः भ्रमरूपा एव। अतएव वियतिविक्षेपे सति धवलिमोपलब्धिः जले भवति। तदानीं स्वसमवायि संयुक्तत्वाख्यसम्बन्धनाशात्। इदानीं जले कथं मधुर एव रसः इति उच्यते? प्रत्यक्षतस्तु न कोऽपि रसः रसनेन्द्रियेण अनुभूयते। यदि उच्यते नारिकेलजलादौ इक्षुरसादौ माधुर्यम् उपलभ्यते इति चेत् न। तत्र समवायेन मधुररसस्याभावात् माधुर्यप्रतीतिस्तु स्वसमवायि संयुक्तत्वसम्बन्धेन पृथ्वीरसः जले भासते न तु समवायेन। तथा च जले समवायेन मधुररसवत्वे न प्रत्यक्षं प्रमाणम् इति चेत् न। हरितक्यादिभक्षणस्य जलरसव्यञ्जकत्वात्। इदानीं रसनायाः जलीयत्वसिद्धिः। अनित्यजलं त्रिविधं भवति। शरीरेन्द्रियविषयभेदात् तत्र इन्द्रियं रसना विद्यते तच्च जलीयं। तत्रानुमानं जायते रसनं जलीयं गन्धाद्यव्यञ्जकत्वे सति रसव्यञ्जकत्वात्। सक्तुरसाभिव्यञ्जक उदकवत्। अत्र रसनापक्षः जलीयत्वं च साध्यं गन्धाद्यव्यञ्जकत्वे सति रसव्यञ्जकत्वं हेतुः। सक्तुरसाभिव्यञ्जक उदकवत् इति दृष्टान्तं। यथा
सक्तुरसस्य प्रत्यक्षज्ञानोत्पादकम् उदकं भवति तथा रसनेन्द्रियमपि गन्धाद्यव्यञ्जकत्वे सति रसप्रत्यक्षजनकत्वात् जलसमवेत द्रव्यत्ववत् भवति। इदानीं तेजोलक्षणं तेजस्त्वजातिसिद्धिश्च निरूप्यते। उष्णस्पर्शवत्तेजः नित्यानित्यभेदेन नित्यं परमाणुरूपम् अनित्यं कार्यरूपं पुनश्च अनित्यतेजसः त्रयो भेदाः शरीरेन्द्रियविषयभेदेन शरीरम् आदित्यलोके प्रसिद्धम् अयोनिजञ्च इन्द्रियं रूपग्राहकं चक्षुः कृष्णताराग्रवर्ती विषयः चतुर्विधः भौम दिव्यो दर्याकरजभेदात् भौमं वह्न्यादिकम् अविन्धनं दिव्यं विद्युदादिः भुक्तस्य परिणामहेतुः उदर्यम् आकरजं सुवर्णादिः तदुक्तं विश्वनाथेन कारिकायाम् उष्णस्पर्शस्तेजसस्तु स्यात् रूपं शुक्लभास्वरं नैमित्तिकं द्रवत्वं तु नित्यतादि च पूर्ववत्। तेजसि समवायसम्बन्धेन 11 गुणाः भवन्ति। ते च गुणाः रूपं स्पर्शः संख्या परिमाणं पृथक्त्वं संयोगः विभागः परत्वम् अपरत्वं द्रवत्वं वेगश्च। तदुक्तम् आचार्य विश्वनाथेन स्पर्शाद्यष्टौ रूपवेगौ द्रवत्वं तेजसो गुणाः। तेजस्त्वजातिसिद्धौ अनुमानञ्च इत्थं समवायसम्बन्धावच्छिन्न जन्य उष्णस्पर्शत्वावच्छिन्न जन्य उष्णस्पर्शनिष्ठ कार्यता निरूपित तादात्म्यसम्बन्धावच्छिन्न जन्य तेजोनिष्ठ कारणता किंचित धर्मावच्छिन्ना कारणतात्वात् अनेन अनुमानेन जन्य तेजस्त्वजातिसिद्धौ समवायसम्बन्धावच्छिन्न जन्य तेजस्त्वावच्छिन्न जन्य तेजोनिष्ठ कार्यता निरूपित तादात्म्य संबंधावच्छिन्न तेजोनिष्ठ कारणता किंचित धर्मावच्छिन्ना कारणतात्वात् इत्यनुमानेन तेजस्त्वजातिः सिद्ध्यति। वस्तुतः तेजः पदशक्यतावच्छेदकतया तेजस्त्वजातिसिद्धेः असतिबाधके शक्यतावच्छेदकतया जातिसिद्धेः सर्वसम्मतत्वात्। चक्षुषः कथं तेजसत्वम् इत्यत्र निरूप्यते। इदानीम् अनित्यतेजसः त्रयो भेदाः तेषु इन्द्रियम् एकं चक्षुरूपं तच्च तैजसम् अनुमानञ्च इत्थं चक्षुस्तैजसं परकीयस्पर्शाद्यव्यञ्जकत्वे सति परकीयरूपव्यञ्जकत्वात् प्रदीपवत्। अत्र चक्षुः पक्षः तैजसं साध्यं परकीयस्पर्शाद्यव्यञ्जकत्वे सति परकीयरूपव्यञ्जकत्वात् इति हेतुः प्रदीपः दृष्टान्तम्। हेतुघटक प्रथमं परकीयपदानुपादाने प्रदीपस्य स्वीय स्पर्शव्यञ्जकत्वात् विशेषणासिद्धिदोषः स्यात्। तद्वारणाय प्रथमं परकीयपदम्। घटादयः पदार्थाः परकीयस्पर्शस्य अव्यञ्जकाः स्वीयरूपव्यञ्जकाश्च सन्ति। तत्र हेतौ व्यभिचारवारणाय द्वितीयं परकीयपदम् उपात्तम्। सुवर्णस्य तैजसत्वसाधनम् इदानीं क्रियते। तेजो विषयस्य चातुर्विध्यं विद्यते। भौम दिव्यो दर्याकरजभेदात् भौमं वह्न्यादिकम् अविन्धनं दिव्यं विद्युदादि भुक्तस्य परिणामहेतु उदर्यम् आकरजं सुवर्णादि। यद्यपि सुवर्णस्य गणना विषयरूपतेजसि विद्यते तथापि सुवर्णस्य पार्थिवत्वं साधयति। सुवर्णं पार्थिवं नैमित्तिकद्रवत्वत्वात् घृतादिवत्। अनेन अनुमानेन सुवर्णस्य पार्थिवत्वे सिद्धे कथं तस्य तैजसत्वम् इति जिज्ञासायां सुवर्णस्य तैजसत्वसाधकानुमानं प्रदर्शयति ग्रन्थकारः। सुवर्णं तैजसम् असतिप्रतिबन्धके अत्यन्तानलसंयोगेऽप्यनुच्छिद्यमानजन्यद्रवत्वात् यन्नैवं
तन्नैवं यथा पृथिवी। अत्र सुवर्णं पक्षः तैजसत्वं साध्यम् असति प्रतिबंधके अत्यंतानलसंयोगेऽप्यनुच्छिद्यमानजन्यद्रवत्वं हेतुः। अत्र सुवर्णत्वं पक्षतावच्छेदकं तच्च द्विविधं पीतिं गुरुत्वाश्रयनिष्ठम् एकं तेजोभागनिष्ठं द्वितीयम् उभयसाधारणं नैकं सुवर्णत्वं पृथिवी तेजस्त्वाभ्यां संकरप्रसंगात्। तथा च पीतिं गुरुत्वाश्रयनिष्ठ सुवर्णत्वस्य पक्षतावच्छेदकत्वे बाधः द्वितीयस्य पक्षतावच्छेदकत्वे आश्रयासिद्धिः इति चेत् न। सुवर्णपदवाच्यत्वं प्रतिबंधका समवधानकालिक अत्यंताग्निसंयोग समानकालीन अनुच्छिद्यमान द्रवत्वाधिकरणत्वं वा पक्षतावच्छेदकम्। अत्र व्यभिचार शंका भवति। सुवर्णात्मके पक्षे हेतुरस्तु तैजसं साध्यं मास्तु। एवं प्रकारेण व्यभिचारी हेतुना तैजसत्वसिद्धिर्न स्यात् इति वक्तुं नैव शक्यते। यतो हि व्यभिचार शंका निवर्तकः तर्कः वर्तते, अतः नाप्रयोजकम् इति। तथा हि कार्यम् अनुमितिः तदुपयोगी व्याप्तिज्ञानं तद्विरोधिनी व्यभिचार शंका। शंका विघटकः तर्कः तर्कजनकः कार्यकारणभावनिश्चयः। तन्निश्चयं प्रति अन्वयव्यतिरेकनिश्चयो प्रयोजकौ पार्थिवद्रवत्वनाशं प्रति जन्यजलद्रवत्वनाशं प्रति च असति प्रतिबंधके अत्यंताग्निसंयोगः कारणम् इति कार्यकारणभावः। तर्कस्तु असति प्रतिबंधके अत्यंतानलसंयोगे सति अनुच्छिद्यमानजन्यद्रवत्वं यदि तैजसत्वव्यभिचारी स्यात् तदा असति प्रतिबंधके अत्यंतानलसंयोगे सति नाश्यं स्यात्। यतो न तथा नाश्यम् अतः न व्यभिचारी। जल तेजो निरूपणानन्तरम् इदानीं वायोर्लक्षणं तस्य के भेदाः इति अत्र निरूप्यते। अपाकजत्वे सति अनुष्णाशीतस्पर्शवत्वं वायोर्लक्षणम्। अनुष्णाशीतस्पर्शवत्वमात्रं यदि लक्षणं विधीयते तदा पृथिव्यामपि एतल्लक्षणं गच्छति। अतः तत्र अतिव्याप्तिः भवति। एतद्दोषवारणाय लक्षणे अपाकजपदोपादानं। पृथिव्याः स्पर्शः पाकजः न तु अपाकजः, अतः नातिव्याप्तिः। अपाकज अनुष्णाशीतस्पर्शवत्वं यद्यपि पटादौ अपि अस्ति, पटे विजातीयतेजःसंयोगास्स्वीकारात् तत्स्वीकारे पटस्य दग्धत्वापत्तेः। तथापि अपाकज अनुष्णाशीतस्पर्शवन्मात्रवृत्ति द्रव्यत्वसाक्षाद्व्याप्यजातिमत्वस्य विवक्षणात् न दोषः। एकम् अन्यदपि लक्षणं संभवति। पाकजस्पर्शवद्वृत्ति अनुष्णाशीतस्पर्शवद्वृत्ति द्रव्यत्वसाक्षाद्व्याप्यजातिमत्वं वायोर्लक्षणं। वायुत्वजातिसिद्धौ अनुमानं प्रमाणम्। समवायसंबंधावच्छिन्न अपाकज अनुष्णाशीतस्पर्शत्वावच्छिन्न अपाकज अनुष्णाशीतस्पर्शनिष्ठ कार्यता निरूपित तादात्म्य संबंधावच्छिन्न वायुनिष्ठ कारणता किंचित धर्मावच्छिन्ना कारणतात्वात् एतादृशानुमानेन वायुत्वजातिः सिद्ध्यति। कारिकायाम् उक्तं विश्वनाथेन अपाकजोऽनुष्णासीत् स्पर्शस्तु पवने मतः। तिर्यग्गमनवानेश ज्ञेयः स्पर्शादिलिङ्गकः। वायोः भेदद्वयं नित्यो नित्यश्च परमाणुरूपो नित्यः तदन्यो अनित्यः अवयवसमवेतश्च। अनित्योऽपि वायुः शरीरेन्द्रियविषयभेदात् त्रिविधः। शरीरम् अयोनिजमेव पिशाचादीनाम् इन्द्रियं त्वक् सर्वशरीरवर्ती प्राणादयः वायोः विषयाः
तदुक्तं विश्वनाथेन कारिकावल्यां प्राणादिस्तु महावायुपर्यन्तो विषयो मतः। यद्यपि शरीरेन्द्रिय विषय प्राणभेदात् अनित्यो वायुश्चतुर्विधः तथापि संक्षेपेण त्रैविध्यम् उक्तम्। स च प्राणः एक एव तथापि हृदादि स्थानभेदात् मुखान्निर्गमनादि क्रियाभेदाच्च पंचसंज्ञां प्राप्नोति। तथा च हृदि प्राणो गुदेपानः समानो नाभिमण्डले उदानः कंठदेशे स्यात् व्यानः सर्वशरीरगः इति स्थानभेदः। क्रियाभेदोऽपि तथैव। मुखनासिकाभ्यां निर्गमनप्रवेशनात् प्राणः, मलादीनाम् अधोनयनात् अपानः, भोक्तस्य समुन्नयनात् समानः, रसादेः ऊर्ध्वनयनात् उदानः, वितननात् व्यानः इति क्रियाभेदात् तत्तत्संज्ञां प्राप्नोति वायुः। त्वगिन्द्रियस्य वायवीयत्वसिद्धिः। शरीरत्वव्यापकत्वे सति इन्द्रियत्वं त्वगिन्द्रियस्य लक्षणं। त्वक्सन्निकर्षे व्यभिचारवारणाय इन्द्रियत्वपदोपादानम्। त्वगिन्द्रियस्य वायवीयत्वसिद्धौ अनुमानप्रमाणं विद्यते। त्वगिन्द्रियं वायवीयं रूपादिषु मध्ये स्पर्शस्यैव अभिव्यञ्जकत्वात् अंगसंगी शैत्याभिव्यञ्जक व्यजन पवनवत्। अत्र त्वगिन्द्रियं पक्षः वायवीयत्वं साध्यम्। अनेन अनुमानेन त्वगिन्द्रियस्य वायवीयत्वं सिद्ध्यति। वायुनिरूपणानन्तरम् आकाशस्य निरूपणम् अस्माभिः क्रियते। शब्दगुणकम् आकाशं तच्च आकाशम् एकं विभुं नित्यं च। आकाशत्वं शब्दाश्रयत्वं। शब्दः आकाशस्य विशेषगुणः। आकाशे षड्गुणाः सन्ति। ते च गुणाः संख्यादि पञ्च शब्दश्च। तदुक्तं मुक्तावल्याम् आकाशस्य तु विज्ञेयः शब्दो वैशेषिको गुणः। अत्र वैशेषिक इति कथनं विशेषगुणान्तरव्यवच्छेदाय। वस्तुतः शब्दविशेषगुणवत्वमेव आकाशत्वं। गुणवत्वम् इत्युक्ते पृथिव्यादौ अतिव्याप्तिः तद्वारणाय शब्द इत्युक्तम्। अत्र गुणपदम् आकाशस्य शब्द एव विशेषगुणः इति द्योतनाय न तु अतिव्याप्तिवारणाय। अथवा दिशि दैशिकसम्बन्धेन काले च कालिकसम्बन्धेन शब्दस्य सत्वात् शब्दत्वम् इत्युक्ते काले दिशि च अतिव्याप्तिवारणाय गुणपदम् उपात्तम्। द्रव्ये गुणस्य समवायसम्बन्धेनैव सत्वात् शब्दः आकाशे समवायसम्बन्धेनैव सत्वात् काले दिशि च नातिव्याप्तिः। आकाशस्य कालस्य दिशश्च एकैकव्यक्तिवृत्तित्वात् तद्वृत्ति आकाशत्वादिकं न जातिः। सजातीयनिष्ठ भेदाप्रतियोगित्वात् अनेक समवेतत्वाभावाच्च। यद्यपि आकाश एक एव तथापि उपाधिभेदात् बहुत्वेन व्यवहारः सिद्ध्यति। एकः सन्नप्युपाधितः इत्युक्तं कारिकावल्याम्। घटाकाशो मठाकाश इत्यादि व्यवहारस्य उपाधिकृतत्वेन असाधकत्वात् आकाशस्य अनेकत्वे प्रमाणं नास्ति इति नीलकण्ठी टीकाकारो वदति। आकाशस्य विभुत्वं नित्यत्वं च कथम् इति जिज्ञासायां वदति ग्रन्थकारः। सर्वमूर्तद्रव्यसंयोगित्वं विभुत्वं, मूर्तत्वं च परिच्छिन्नपरिमाणवत्वं। सर्वेषु परिच्छिन्नद्रव्येषु आकाशस्य संयोगात् विभुत्वं सिद्धं। विभुत्वाच्च तस्य निरवयवत्वं नित्यत्वं च सिद्धं। यज्जन्यं तदणुपरिमाणं मध्यम परिमाणं वा भवेत्। आकाशस्य तु विभुत्वात्
न तस्य जन्यत्वम्। अजन्यो भावपदार्थश्च अविनाशी भवति इति अजन्यत्वात् अविनाशित्वाच्च आकाशः नित्यः। अत्रेयं जिज्ञासा भवति यत् आकाशसद्भावे किं प्रमाणम् इति चेत् अत्र उच्यते अनुमानप्रमाणेन आकाशस्य सिद्धिः भवति। आकाशस्य प्रत्यक्षं नैव सम्भवति। यदि उच्यते आकाशे नीलरूपस्य प्रतीतेः तद्वत्त्वेन आकाशस्य सिद्धिः भवतीति चेत् न। नीलं नभः इति प्रतीतेः भ्रमत्वात् सूर्यकिरणस्यैव तत्र भानात्। तथा च शब्दाश्रयत्वेन आकाशः अनुमीयते। अत्र पुनः जिज्ञासा भवति शब्दस्य गुणत्वे सिद्धे एव तदाश्रयत्वेन आकाशस्य सिद्धिर्भवेत्। शब्दस्य गुणत्वमेव व्याहतम्। तथा हि भाट्टमीमांसकाः शब्दस्य द्रव्यत्वम् अभ्युपगच्छन्ति। तस्मात् शब्दाश्रयत्वेन कथम् आकाशसिद्धिः इति चेत् शब्दः गुणः चक्षुर्ग्रहणायोग्य बहिरीन्द्रियग्राह्य जातिमत्वात् स्पर्शवत्। यथा स्पर्शः चक्षुरीन्द्रियग्रहणायोग्यत्वे सति त्वक् रूप बहिरीन्द्रियग्राह्यत्वे सति स्पर्शत्वजातिमान् इति तस्य गुणत्वं। तथा शब्दोपि चक्षुरीन्द्रियग्रहणायोग्यत्वे सति श्रवणरूप बहिरीन्द्रियग्राह्यत्वे सति शब्दत्वजातिमान् इति शब्दस्य गुणत्वं। गुणत्वाच्च शब्दः द्रव्यसमवेतः संयोगवत्। स च शब्दः न पृथिव्यादिचतुष्टयस्य स्पर्शवद्द्रव्यस्य विशेषगुणः। अग्निसंयोगासमवायिकारणकत्वाभावे सति अकारणगुणपूर्वकत्वाभावे सति प्रत्यक्षत्वात् सुखवत्। स्पर्शवद्द्रव्यगतानां विशेषगुणानाम् असमवायिकारणं क्वचित् अग्निसंयोगो भवति। यथा पाकजगुणानां क्वचित् कारणगुणो भवति यथा पटगुणानाम् इति। एते गुणाः अग्निसंयोगासमवायिकारणकाः कारणगुणपूर्वकाः। यो गुणः कारणगुणात् अनुवर्तते स कारणगुणपूर्वकः। यथा तन्तुगुणात् अनुवर्तमानः पटगुणः। एते च स्पर्शवद्द्रव्यगुणाः प्रत्यक्षविषयाः। शब्दस्तु प्रत्यक्षग्राह्योऽपि न अग्निसंयोगासमवायिकारणकः न च कारणगुणपूर्वकः। शब्दो न दिक्कालमनसां गुणः शब्दस्य विशेषगुणत्वात् दिक्कालमनसां च विशेषगुणरहितत्वात्। नात्मविशेषगुणः बहिरीन्द्रियग्राह्यत्वात्। इत्थञ्च शब्दाधिकरणं नवमं द्रव्यम् आकाशात्मकं स्वीकरणीयम्। अधुना श्रोत्रस्य कथम् आकाशत्वम् इति निरूप्यते। आकाशस्य इन्द्रियं श्रोत्रं विद्यते। तच्च इन्द्रियम् आकाशात्मकं नित्यमेव न तु अनित्यम्। आकाशस्य एकत्वेपि श्रोत्रं पुरुषभेदेन भिन्नं भवति। तदुक्तं कारिकावल्यां विश्वनाथेन। इन्द्रियं तु भवेत् श्रोत्रमेकः सन्नप्युपाधितः। अत्र कर्णसंस्कुली एव उपाधिः। अत्र जिज्ञासा जायते यत् आकाशीय शरीरनिरूपणम् उपेक्ष्य कथम् इन्द्रियनिरूपणम् इत्यत आह मुक्तावल्यां। तत्र च शरीरस्य विषयस्य च अभावात् इन्द्रियं दर्शयति। एतावता आकाशीयस्य चेष्टाश्रयस्य शरीरस्य उपभोगसाधनस्य विषयस्य च असत्वादेव तयोर्निरूपणासम्भवात् इन्द्रियनिरूपणमेव विश्वनाथेन कृतम्। विषयसङ्ग्रहः क्रियते। न्यायवैशेषिकदर्शने तावत् पृथिव्यप्तेजो वायुवाकाशकाल दिगात् 9 द्रव्याणि प्रथितानि सन्ति। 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 9 द्रव्याणि प्रथितानि सन्ति।
तेषु द्रव्येषु मध्ये जल तेज वायुवाकाशादीनां चतुर्णां द्रव्याणाम् अस्मिन् प्रघट्टके समीक्षणं कृतं विद्यते। तत्र जललक्षणं तावत् शीतस्पर्शवत्य आपः तच्च द्विविधं नित्यम् अनित्यं च नित्यं परमाणुरूपम् अनित्यं कार्यरूपं पुनः कार्यरूपं जलं त्रिविधं शरीरेन्द्रिय विषयभेदात् शरीरम् अयोनिजमेव वरुणलोके प्रसिद्धम् इंद्रियं रसग्राहकं रसनं जिह्वाग्रवर्ती विषयः सरित्समुद्रादयः। जलत्वजाति सिद्धिश्च समवाय संबंधावच्छिन्न कार्यत्वावच्छिन्न कार्यता निरूपित तादात्म्य संबंधावच्छिन्ना जलनिष्ठा कारणता किंचित धर्मावच्छिन्ना घटनिष्ठ कार्यता निरूपित कपालनिष्ठ कारणतावत् इत्यनुमानेन जलत्वजातिः सिद्ध्यति। तेजस्त्वजातिस्तु तथैव जलत्वजातिवत् तेजस्त्वजातिरपि सिद्ध्यति। तच्च तेजः रूपग्राहकं चक्षुः उष्णस्पर्शवत् तेजः तच्च तेजः त्रिविधं शरीरेन्द्रिय विषयभेदात् शरीरेन्द्रिय विषयः तावत् अनित्य तेजसः भेदाः सन्ति। तत्र शरीरम् आदित्यलोके प्रसिद्धम् इंद्रियं चक्षुः कृष्णताराग्रवर्ती विषयः चतुर्विधः भौम दिव्य उदरी आकरज भेदात् तत्र भौमं वह्न्यादिकम् अविन्धनं दिव्यं विद्युदादिः आकरजं सुवर्णादिः एतावता चतुर्विधोपि अनित्य तेजसः भेदाः निरूपिताः सन्ति। वायोः लक्षणं तावत् अनुष्णाशीतस्पर्शवत्वम् अथवा अनुष्णाशीतस्पर्शवत्वमात्रं वायोः लक्षणं स्पर्शवत्वं चतुर्णां द्रव्याणां विद्यते। पृथिव्यां स्पर्शवत्वं जले स्पर्शवत्वं तेजसि स्पर्शवत्वं वायौ च स्पर्शवत्वं विद्यते किन्तु अनुष्णाशीतस्पर्शवत्वं पृथिव्यां वायौ च विद्यते। तदुक्तम् अपाकजत्वे सति अनुष्णाशीतस्पर्शवत्वं वायोर्लक्षणं पृथिव्यां पाकजस्पर्शवत्वं विद्यते न तु अपाकजस्पर्शवत्वम् अतः तत्र नातिव्याप्तिः। आकाश निरूपण प्रसंगे तावत् शब्दगुणकम् आकाशम् इत्युक्तम् आचार्यैः विश्वनाथपादैः। कथं शब्दगुणकम् आकाशम् इत्युक्ते शब्द एव विशेषगुणः आकाशे तिष्ठति न तु अन्योपि विशेषगुणः आकाशे तिष्ठति। यद्यपि आकाशे षड्गुणाः सन्ति संख्या परिमाणं पृथक्त्वं संयोगः विभागः शब्दश्च किन्तु संख्यादि पंचगुणाः न तावत् विशेषगुणाः अपितु सामान्यगुणाः एव सन्ति। अतः शब्दगुणकम् आकाशम् इति लक्षणे कृते आकाशे शब्द एव विशेषगुणः इति द्योतनाय विद्यते। आकाशत्वं शब्दाश्रयत्वं स च शब्दः समवाय संबंधेनैव आकाशे विद्यते। शब्दः गुणः आकाशं च द्रव्यम् अतः गुण गुणिनोः समवायः। एतावता अनेन प्रकारेण एतद्व्याख्यानं भवद्भिः धैर्येण श्रुतं मन्ये। अनेन व्याख्यानेन भवतां सर्वेषां लाभः भविष्यति इत्युक्त्वा अहं स्वकीयं व्याख्यानम् अत्रैव पूरयामि। धन्यवादः।
संस्कृत EPG पाठशालायां भवतीनाञ्च अत्र स्वागतम्। अहमस्मि महानंद झा। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे न्यायविभागे उपाचार्यपदे कार्यरतोऽस्मि। अद्यतन व्याख्यानस्य विषयः विद्यते मुक्तावली ग्रन्थस्य काल दिक् आत्मनः किं स्वरूपम् इति विषयम् अवलम्ब्य तावत् प्रास्ताविकरूपेण प्रथमं किञ्चित् अत्र उपस्थापये। न्यायसिद्धान्तमुक्तावल्याः रचनाकारः श्री विश्वनाथपञ्चानन भट्टाचार्यो विद्यते। विश्वनाथपञ्चानन भट्टाचार्यः तावत् प्रथमं कारिकावली एव रचिता, अनन्तरं कारिकावल्याः व्याख्यानभूता मुक्तावली ग्रन्थस्यापि रचना तेनैव विहिता। मुक्तावल्यां तावत् नवद्रव्याणि स्वीकृतानि सन्ति। पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि नवैव इति नवद्रव्याणि सन्ति। पूर्वव्याख्याने पृथिव्यप्तेजो वायुवाकाशानाम् उपरि व्याख्यानं मया विहितम्। अनन्तरं काल दिक् आत्मनः किं स्वरूपम् इति विषयम् अवलम्ब्य अत्र किञ्चित् उपस्थापयामि। कालस्य किं लक्षणम् इति जिज्ञासायां विश्वनाथः वदति, जन्यानां जनकः कालः जगताम् आश्रयो मतः। समस्त जन्यानां कार्याणां जनकः काल एव। स च कालः एक एव, तथापि उपाधिभेदेन अतीतादि व्यवहारहेतुः कालः इति आचार्याः कथयन्ति। तत्र अतीतादिव्यवहारहेतुः कालः इति काललक्षणं भवति। यदि व्यवहारहेतुत्वं कालस्य लक्षणम् इत्येव लक्षणं क्रियते चेत् व्यवहारहेतुभूताः घटादयः अपि सन्ति, तत्र कालस्य लक्षणं गच्छति। अतः घटादौ भवति काललक्षणस्य अतिव्याप्तिः। अतः अतीतादिव्यवहारहेतुत्वं कालस्य लक्षणं क्रियते। कालत्वं न जातिः, यतोहि जातिबाधकाः षड् सन्ति। व्यक्तेरभेदस्तुल्यत्वं, संकरोत्थानवस्थितिः, रूपहानिरसम्बन्धो जातिबाधकसंग्रहः। कालस्य एकत्वात्, एक व्यक्तिमात्रवृत्तित्वात् कालत्वं न जातिः। अयञ्च कालः एकः नित्यः विभुद्रव्यं च। तथैव दिशः किं स्वरूपम् इति जिज्ञासायां प्राच्यादिव्यवहारहेतुः दिक् इति दिशः लक्षणं सम्भवति। प्राच्यादि इत्यत्र आदिपदेन प्रतीचि, अवाचि, उदीचि एतासां ग्रहणं भवति। अतः प्राच्यादिव्यवहारहेतुर्दिक् इति अस्य परिष्कृतं लक्षणं सम्भवति। दिक्त्वमपि न जातिः, यतोहि दिशा एक एव। अतः व्यक्तेरभेदस्य जातिबाधकस्य सत्वात् दिक्त्वं न जातिः, किन्तु उपाधिः। यद्यपि दिशा एक एव, तथापि उपाधिभेदेन सा चतुर्विधतां भजते। एवमेव आत्मनः किं स्वरूपम् इति जिज्ञासायां ज्ञानाधिकरणम् आत्मा इति आचार्याः आत्मनः लक्षणं प्रस्तुवन्ति। ज्ञानस्य अधिकरणम् आत्मा भवति। आत्मनि चतुर्दश गुणाः समवायसम्बन्धेन तिष्ठन्ति। अतः चतुर्दश गुणवान् आत्मा भवति। आत्मविषये बहुवादाः प्रचलिताः सन्ति।
तत्र चार्वाकाः शरीरमेव आत्मत्वम् अभ्युपगच्छन्ति, किन्तु नैयायिकः तस्य खण्डनं करोति। खण्डनप्रसङ्गे नैयायिकः वदति, यदि शरीरमेव आत्मा स्यात् तर्हि दोषो भवति। शरीरस्य न चैतन्यं मृतेषु व्यभिचारतः इत्यनया कारिकया नैयायिकः शरीरात्मवादं खण्डयति। एवमेव केचन एकदेशी चार्वाकाः सन्ति, तेषां मते इन्द्रियम् एव आत्मा। तन्मतमपि खण्डयति नैयायिकः। विश्वनाथः कारिकावल्यां वदति, तथात्मं चेत् इन्द्रियाणाम् उपघाते कथं स्मृतिः। एतावता इन्द्रियात्मवादस्यापि खण्डनं भवति। केचन मन आत्मवादिनः सन्ति, मनोपि न तथा ज्ञानाद्यनध्यक्षं तदा भवेत् इत्यनया कारिकया मनसः आत्मत्वमपि खण्डितं भवति। अद्वैतवेदान्तिनः नित्यविज्ञानमेव आत्मा इति वदन्ति, किन्तु विज्ञानात्मवादिनां वेदान्तिनामपि मतं नैयायिकः खण्डनं करोति। एवमेव बौद्धानां क्षणिकविज्ञानात्मवादं, साङ्ख्यानामपि मतं तथैव निराकृतं भवति। इमे सर्वेपि विषयाः यथाक्रमम् अत्र मया उपस्थाप्यते। तत्र प्रथमं कालस्य किं स्वरूपं, तस्य किं लक्षणम् इति विषयम् अवलम्ब्य अत्र मया किञ्चित् उपस्थाप्यते। कालस्य लक्षणं जन्यानां जनकः कालो जगताम् आश्रयो मतः इति विश्वनाथः। कार्यमात्रं प्रति कालः निमित्तकारणं भवति। कालः न समवायिकारणं, द्रव्यत्वाच्च न असमवायिकारणं। तथा च कालिकसम्बन्धावच्छिन्न, कार्यत्वावच्छिन्न, कार्यता निरूपित, तादात्म्यसम्बन्धावच्छिन्न, अधिकरणत्वावच्छिन्न कारणत्वं काललक्षणं। दिशि अतिव्याप्तिवारणाय कालिकसम्बन्धावच्छिन्नत्वपदम्, अदृष्टादौ च अतिव्याप्तिवारणाय अधिकरणत्वावच्छिन्नस्य प्रवेशः। कार्यमात्रं प्रति कालस्य निमित्तकारणत्वे प्रमाणञ्च तदुत्पत्त्यधिकरणस्य तदुत्पत्तिहेतुत्वं, तदुत्पत्तिहेतुश्च तद्धेतुत्वम् इति नियम एव। कालस्य कार्योत्पत्त्यधिकरणत्वं तु अद्य घटो भविष्यति, श्वः घटो भविता इति प्रत्ययः। अत्र जिज्ञासा भवति यत् तत्तत्कार्यविशेषं प्रति तत्तत्कालविशेषस्य हेतुत्वसिद्धावपि कार्यसामान्यं प्रति कालस्य कथं कारणत्वम् इति चेन्न। यद्विशेषयोः कार्यकारणभावे असतिबाधके तत्सामान्ययोरपि इति न्यायेन कार्यमात्रं प्रति कालस्य हेतुत्वं सिद्ध्यति। उक्तञ्च न सोऽस्ति प्रत्ययो लोके यत्र कालो न भासते, स च कालः कश्चित् अतीन्द्रियः अखण्डो नित्यो विभुपदार्थः। एतादृशस्य कालस्य सद्भावे किं प्रमाणम् इति चेत् इदानीम् इत्यादि प्रतीतौ कालविशेषो विषयी भवति इति कृत्वा कालस्य सिद्धेः। अतएव वैयाकरणैः कालवाचकात् इदमादिशब्दात् दानीमादयः प्रत्यया विहिताः। अत्र पुनः जिज्ञासा भवति यत् निरूपस्य कालस्य प्रतीतिर्नाभिमता। इदानीं तदानीम् इत्यादि शब्देन च क्रियादिजन्यवस्तूनाम् एव कालत्वेन प्रतीतिः भवति, न तु कश्चित् अखण्डः काल इति चेत् उच्यते इदानीं घटः इत्यादि प्रतीतिः सूर्यपरिस्पन्दादिकं
यदा विषयीकरोति तदा सूर्यपरिस्पन्दादिना घटादेः सम्बन्धो वाच्यः। सूर्यपरिस्पन्दादिना क्रियाभिः घटादिजन्यपदार्थानां च साक्षात् सम्बन्धाभावात् तत्सम्बन्धघटकः कश्चित् अखण्डः विभुपदार्थः स्वीकरणीयः स एव कालः। सूर्यपरिस्पन्दस्य घटादिना योऽयं सम्बन्धः स संयोगाख्यसम्बन्धः इति नैव स्वीकरणीयः। द्रव्ययोरेव संयोगः इति नियमात् सूर्यपरिस्पन्दरूपे कर्मणि संयोगासम्भवात्। तथैव समवायोऽपि न सूर्यनिष्ठक्रियायाः घटे समवायाभावात्। अतएव स्वसंयोगिसंयोगरूपः कश्चन सम्बन्धः स्वीकरणीयः। तथा च स्वस्य सूर्यपरिस्पन्दस्य आश्रयः सूर्यः, तत्संयोगी कालः, तत्संयोगश्च घटे इति तत्सम्बन्धघटकतया कालः सिद्ध्यति। न च आकाशादिकमेव तत्सम्बन्धघटकम् इति वाच्यम्। आकाशदिगात्मनां विनिगमनाविरहेण सम्बन्धघटकत्वायोगात् अतिरिक्तस्यैव कालस्य सम्बन्धघटकत्वकल्पनं युक्तिसिद्धम्। अतिरिक्तकालसिद्धौ च तस्य जगदाश्रयत्वं निर्विवादम्। कालसिद्धौ प्रमाणान्तरमपि विद्यते। उक्तञ्च विश्वनाथेन कारिकायां परापरत्वधीहेतुः क्षणादिः स्यादुपाधितः। अयमस्मात् ज्येष्ठः इति ज्येष्ठे परत्वप्रत्ययः, अयमस्मात् कनिष्ठः इति कनिष्ठे अपरत्वप्रत्ययः इत्येतयोः असाधारणं निमित्तं काल एव। अयं च परत्वापरत्वप्रत्ययः परत्वापरत्वगुणविशेषनिबन्धनः। तथा च कालिकपरत्वापरत्वे असमवायिकारणजन्ये भावकार्यत्वात् घटादिवत् इत्यनुमानेन तयोः असमवायिकारणं कालपिण्डसंयोगः सिद्ध्यति। तादृशसंयोगाश्रयश्च काल इति कालसिद्धेः। एतादृशः कालः एकः नित्यः विभुश्च। उक्तञ्च तर्कसंग्रहे सचैको विभुर्नित्यश्च। कालोपाधेः किम् इति अत्र प्रस्तूयते। कालस्तु एक एव। एकस्य कालस्य सिद्धौ क्षण, दिन, मास, वर्षादि समयभेदः न स्यात्। अत उक्तं कारिकायां क्षणादिः स्यादुपाधितः। यद्यपि कालः एकः तथापि उपाधिभेदात् क्षणादिव्यवहारविषयो भवति। स च उपाधेः स्वजन्यविभागप्रागभावावच्छिन्नं कर्म पूर्वसंयोगावच्छिन्नविभागो वा पूर्वसंयोगनाशावच्छिन्न उत्तरसंयोगप्रागभावो वा उत्तरसंयोगावच्छिन्नं कर्म वा इति उपाधयः सन्ति। तत्र प्रथमः क्रिया, द्वितीयः क्रियातो विभागः, तृतीयः विभागात् पूर्वसंयोगनाशविशिष्ट उत्तरसंयोगप्रागभावः, चतुर्थः उत्तरसंयोगविशिष्टक्रिया। प्रथमः स्वं मूर्तद्रव्यनिष्ठा क्रिया। क्रियया विभागस्य प्रागभावः स्वक्षणे एव वर्तते इति प्रागभावविशिष्टा क्रिया स्व एव प्रथमोपाधिः। तेन काले अयं प्रथमः क्षणः इति व्यवहारो जायते। तथा च स्वजन्यविभागप्रागभावावच्छिन्नं यत् स्वं स एव प्रथमक्षणत्वव्यवहारोपैकोपाधिः। प्रागभावानङ्गीकर्तृनवीनां मते तु स्वजन्यविभागानवच्छिन्नं स्वयमेव क्रिया उपाधिः। प्रतिक्षणं क्रियोत्पत्तौ मानाभावेन द्वितीयादिक्षणेषु तादृशव्यवहारोपैकोपाधिः द्वितीयोपाधिः। स च पूर्वसंयोगावच्छिन्नविभागः। मूर्तद्रव्यस्य यः पूर्वदेशेन संयोगः क्रियासमये आसीत् अव्यवहितोत्तरत्वसम्बन्धेन तादृशसंयोगविशिष्टो यः क्रियाजन्यो विभागः स द्वितीयक्षणोपाधिः। विभागमात्रस्य उपाधित्वे
विभागोत्तरकालेऽपि द्वितीयक्षणत्वापत्तिः पूर्वसंयोगमात्रस्य तथात्वे तु विभागपूर्वकालेऽपि द्वितीयक्षणत्वापत्तिः उभयोपाधिदाने तु पूर्वसंयोग-विभागयोः अधिकरणे काले एव द्वितीयक्षणत्वव्यवहारः। तृतीयक्षणोपाधिस्तावत् पूर्वसंयोगनाशावच्छिन्न उत्तरसंयोगप्रागभावः। क्रियाकाले यः पूर्वदेशे मूर्तद्रव्यस्य संयोगः तादृशसंयोगध्वंसविशिष्टो यो जनिष्यमाणस्य उत्तरसंयोगस्य प्रागभावः स तृतीयक्षणोपाधिः। पूर्वसंयोगनाशमात्रस्य तृतीयक्षणोपाधित्वे पूर्वसंयोगनाशोत्तरक्षणेऽपि तृतीयक्षणत्वापत्तिः उत्तरसंयोगप्रागभावमात्रस्य तथात्वे च पूर्वसंयोगनाशात् प्राक्कालेऽपि क्षणत्वापत्तिः स्यात्। अतः उभयम् उपात्तम्। नव्यनैयायिकानां मते तु स्वजन्यसंयोगानवच्छिन्न स्वजन्यविभागजन्यसंयोगनाश एव तृतीयोपाधिः। चतुर्थक्षणोपाधिस्तु उत्तरसंयोगावच्छिन्नं कर्म इति उत्तरदेशवर्ती संयोगविशिष्टा क्रिया एव चतुर्थक्षणोपाधिः। स्वं क्रिया चतुर्थक्षणपर्यन्तस्थायित्वात् उपाधिर्भवति। उत्तरसंयोगमात्रस्य उपाधित्वे उत्तरसंयोगातिरिक्तस्य पञ्चमक्षणवृत्तिकालस्यापि चतुर्थक्षणत्वापत्तिः स्यात्। क्रियामात्रस्य उपाधित्वे च क्षणचतुष्टयेऽपि चतुर्थक्षणत्वापत्तिः स्यात्। अतः उभयोपादानम्। महाप्रलये क्षणव्यवहारस्तु ध्वंसेन उपपादनीयः। इदानीं दिक्सिद्धिः क्रियते। प्राच्यादिव्यवहारहेतुर्दिक् सा च एका नित्या बिभ्भी च। श्रीविश्वनाथः अवादीत् कारिकायां दूरान्तिकादिधीहेतु रेका नित्या दिगुच्यते उपाधिभेदादेकापि प्राच्यादिव्यपदेशभाक्। इयं प्राची, इयं प्रतीचि, इयं उदीचि, इयं अवाचि इति व्यवहाराणां हेतुः दिक् भवति। अत्र दूरत्वम् अन्तिकत्वं च दैशिकसम्बन्धेन बोध्यं। तद्बुद्धेरसाधारणं कारणं दिगेव। सा च कार्यमात्रं प्रति साधारणनिमित्तकारणम्। एवञ्च दिग्विशेषणतासम्बन्धावच्छिन्न कार्यतानिरूपित तादात्म्यसम्बन्धावच्छिन्न कारणत्वं दिशो लक्षणम्। यत्किमपि मूर्तद्रव्यम् अवधिं कृत्वा येषु केषुचिन्मूर्तेषु इदमस्मात् परम् इदमस्मात् अपरम् इति ज्ञानम् उत्पद्यते तादृशज्ञाने परत्वापरत्वे निमित्तकारणे संयुक्तसंयोगभूयस्त्वाश्रयत्वं परत्वं संयुक्तसंयोगाल्पीयस्त्वाश्रयत्वम् अपरत्वं दैशिकपरत्वापरत्वे प्रति असाधारणं कारणं दिगेव भवति। दैशिकपरत्वापरत्वयोः असमवायिकारणसंयोगाश्रयतया लाघवात् एका दिक् सिद्ध्यति। काशीतो गयापेक्षया कलिकतायां परत्वं कलिकतापेक्षया च गयायाम् अपरत्वं तस्य समवायिकारणं कलिकता गया च असमवायिकारणं दिग्गयासंयोगः दिक् कलिकतासंयोगश्च। तस्याश्रयः एकः गया कलिकता वा द्वितीयस्तु दिगेव। अत्रानुमानं दैशिकपरत्वापरत्वे असमवायिकारणसंयोगजन्ये भावत्वे सति कार्यत्वात् घटवत्। सजातीयप्रतियोगिकभेदशून्यापि दिक् उपाधिभेदात् प्राची प्रतीचि अवाचि उदीचि इति व्यवहारं भजते। यत्पुरुषस्य उदयगिरिसन्निहिता या दिक् सा तस्य प्राची, उदयगिरिव्यवहिता या दिक् सा प्रतीचि। एवं यत्पुरुषस्य
सुमेरु सन्निहिता यादिक सा उदीची तद व्यवहिता तु अवाची। सर्वेषामेव वर्षाणां मेरुरुत्तरतः स्थितः इति नियमात्। अत्र दिक्पदं मूर्तमात्रोपलक्षकं तथा च यन्मूर्तात् उदयगिरिसन्निहितं यन्मूर्तं सा ततः प्राची यथा काशी तो गया। यस्मात् उदयाचल विप्रकृष्टं यन्मूर्तं तत्तस्य प्रतीचि यथा दिशि संख्या परिमाणं पृथक्त्वं संयोगः विभागश्च पंचगुणाः समवायसम्बन्धेन तिष्ठन्ति। अत्र न कोऽपि विशेषगुणः भवति। इदानीम् आत्मनो लक्षणम् आत्मत्वजातिसिद्धिश्च अत्र उपस्थाप्यते। ज्ञानाधिकरणम् आत्मा इति अन्नं भट्टः स च द्विविधः जीवात्मा परमात्मा च। जीवात्मा अल्पज्ञः नित्यः विभुश्च भवति, किन्तु परमात्मा सर्वज्ञः नित्यः विभुश्च भवति। जीवात्मनि 14 गुणाः समवायसम्बन्धेन तिष्ठन्ति। ते च गुणाः बुद्धिः, सुखं दुःखम्, इच्छा द्वेषः, प्रयत्नः, संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः, धर्मः, अधर्मः, भावनाख्यसंस्कारश्चेति। तथा चोक्तं विश्वनाथेन बुद्ध्यादिषट्कं संख्यादिपञ्चकं भावना तथा धर्माधर्मौ गुणा एते ह्यात्मनः स्युश्चतुर्दश। एवमेव परमात्मनि 8 गुणाः समवायसम्बन्धेन तिष्ठन्ति। संख्यादयः पंचबुद्धिरिच्छा यत्नोऽपि चेश्वरे। जीवात्मनि बुद्धि सुख दुखेच्छा द्वेष प्रयत्न धर्माधर्म भावना प्रयत्नाश्च 10 विशेषगुणाः अन्ये च सामान्यगुणाः सन्ति। ईश्वरेऽपि बुद्धिः इच्छा प्रयत्नः विशेषगुणाः सन्ति। अन्ये संख्यादयः 5 सामान्यगुणाः भवन्ति। आत्मत्वजातिसिद्धिः। आत्मा इन्द्रियस्य शरीरस्य च अधिष्ठाता भवति। तदुक्तं मुक्तावलीकारेण विश्वनाथेन आत्मेन्द्रियाद्यधिष्ठाता करणं हि सकर्तृकम्। तथा च इन्द्रियाद्यधिष्ठातृत्वम् आत्मनो लक्षणं। यत् करणं भवति तत् सकर्तृकं भवति। यथा वृक्षद्वैधीभावस्य करणं कुठारः कर्त्रा चेतनेन अधिष्ठितः, तथा ज्ञानकरणम् इन्द्रियं चेतनेन कर्त्राधिष्ठितं भवति, सैव आत्मा। आत्मलक्षणानन्तरम् आत्मत्वजातिसिद्धिप्रकारः प्रदर्श्यते। मुक्तावल्यां विश्वनाथः वदति आत्मत्वजातिस्तु सुखदुःखादिसमवायिकारणतावच्छेदकतया सिद्ध्यति। अत्रानुमानं समवायसम्बन्धावच्छिन्न सुखत्वावच्छिन्न सुखनिष्ठकार्यता निरूपित तादात्मसंबंधावच्छिन्न आत्मनिष्ठा कारणता किंचित धर्मावच्छिन्ना कारणतात्वात् घटनिष्ठ कार्यता निरूपित कपालनिष्ठ कारणतावत्। अहम सुखी इत्यादि प्रतीति बलात् आत्मत्वजातिः यद्यपि प्रत्यक्ष सिद्धा तथापि समस्तानाम् आत्मनां प्रत्यक्षा संभवात् सकलात्मसु आत्मत्वजाति सिद्ध्यर्थम अनुमानस्यैव आवश्यकत्वात् अनुमानं प्रदर्शितम्। अत्र जिज्ञासा जायते यत् आत्मत्वजातिः ईश्वरे अस्ति न वा। ईश्वरे सुखानुत्पादेन सुखसमवायिकारणत्वस्य तत्र अभावात् तत्र आत्मत्वजातिः न स्यात् इत्याशंकायाम् आह ईश्वरेऽपि आत्मत्वजातिः अस्त्येव। सुखाद्युत्पत्तौ अदृष्टस्यापि कारणत्वम् अभ्युपेयते। परमात्मनि अदृष्टरूपकारणाभावात् न सुखाद्युत्पत्तिः। कारणता द्वेधा स्वरूपयोग्यता फलोपधायकता रूपा च। ईश्वरे फलोपधायकता रूपा कारणतायाः असत्त्वेपि स्वरूपयोग्यता रूप कारणता अस्त्येव। अतः स्वरूपयोग्यता रूप कारणतावच्छेदकतया आत्मत्वजातिः सिद्ध्यति। तच्च आत्मत्वम् ईश्वरेऽप्यस्ति। एकदेशी नव्यनैयायिकानां मते सुखादिसमवायिकारणतावच्छेदकतया न आत्मत्वजातिः सिद्ध्यति।
अपितु जीवत्वजातिरेव। यतो हि अन्यूनानतिरिक्तवृत्तिधर्म एव जातिपदव्यवहार्यो भवति। अतिप्रसक्तधर्मस्य अवच्छेदकत्वे प्रमाणाभावात्। एवं स्थितौ आत्मपदेन जीवस्यैव ग्रहणे ईश्वरस्य दशमद्रव्यत्वापत्तिः इति नैव वाच्यं। ज्ञानवत्वेन आत्मनो विभागकरणान्नानुपपत्तिः। जातिस्तु जीवत्वं किन्तु विभागः ज्ञानवत्वेन भवति। आत्मविषये चार्वाकमतखण्डनम् अत्र उपस्थाप्यते। चार्वाकः ज्ञानं प्रति शरीरं कारणम् इति स्वीकरोति। चैतन्यं ज्ञानं समवायसम्बन्धेन शरीरे भवति इति तन्न सम्यक्। मृतशरीरे व्यभिचारदर्शनात् तदुक्तं शरीरस्य न चैतन्यं मृतेषु व्यभिचारतः। अत्रायम् अभिसन्धे अहं स्थूलः अहं कृशः इत्यादौ सर्वत्र अहमित्याकारकप्रत्ययस्य विषयः शरीरमेव भवति। एवञ्च चेतनोऽहं करोमि इत्यादि प्रतीत्या च शरीरस्यैव चैतन्यस्य आश्रितत्वं दृश्यते। अतः शरीरमेव ज्ञानाधिकरणम् आत्मा इति चार्वाकाणाम् अभिप्रायः। अत्र चार्वाकमतस्य खण्डनं सप्रमाणं नैयायिकः विदधाति शरीरस्य न चैतन्यम् इत्यादिना। मृतशरीरे चैतन्याभावदर्शनात् शरीरं न चैतन्याश्रयः। यदि शरीरं चैतन्याश्रयः कर्तृत्वाश्रयश्च स्यात् तदा मृतशरीरेपि चैतन्यम् उपलभ्येत। न चोपलभ्यते तस्मात् शरीरं न ज्ञानाधिकरणम्। अपि च शरीरस्य आत्मत्वस्वीकारे शरीराङ्गनाशे सति शरीरनाशात् आत्मनोऽपि नाशापत्तिः स्यात्। अत्र वादी पुनः शङ्कते ननु चैतन्यं ज्ञानादिकमेव मुक्तात्मनां त्वन्मत इव मृतशरीराणामपि तदभावे का क्षतिः? प्राणाभावेन ज्ञानाभावस्य सिद्धिः इति चेत् न। शरीरस्य चैतन्ये बाल्ये विलोकितस्य वार्धक्ये स्मरणानुपपत्तेः। यदि शरीरमेव आत्मा स्यात् तर्हि बाल्ये अनुभूतस्य विषयस्य वार्धक्ये स्मरणं न स्यात्। अनुभवाश्रयस्य बाल्यशरीरस्य वार्धक्ये अभावात् अनुभवस्मरणयोः सामानाधिकरण्यनियमात् न च बाल्यशरीरं वार्धक्येऽपि अस्ति इति वाच्यं। शरीराणाम् अवयवोपचयापचयैः उत्पादविनाशशालित्वात्। यदि कश्चित् ब्रूयात् पूर्वशरीरोत्पन्नसंस्कारेण द्वितीयशरीरे स्मृतिजनकः संस्कारः उत्पद्यते इति चेत् न। अनन्तसंस्कारकल्पने गौरवात् शरीरातिरिक्त आत्मत्वकल्पने लाघवः। अतः शरीरस्य न कर्तृत्वं चेतनत्वं वा। यश्च चेतनः कर्ता स शरीराद् भिन्नः आत्मा एव। इन्द्रियात्मवादः अत्र उपस्थाप्यते। इदमपि मतम् एकदेशी चार्वाकाणामेव। इन्द्रियाणां कर्तृत्वं तैः स्वीक्रियते। चक्षुरादीनाम् इन्द्रियाणामेव ज्ञानादिकं प्रति कर्तृत्वं स्यात् विरोधे साधकाभावात्। अत उक्तं तथात्मं चेत् इन्द्रियाणाम् उपघाते कथं स्मृतेः। इन्द्रियाणां चैतन्यं चेत् चक्षुरादीनां नाशे सति पूर्वं चक्षुरादिना साक्षात्कृतानां रूपाणां स्मरणं न स्यात् अनुभवयितुः अभावात्। अन्येन अनुभूतस्य अन्येन स्मरणासंभवात् अनुभवस्मरणयोः एककर्तृत्वनियमात् भवति च योऽहं घटम् अद्राक्षं सोऽहम् इदानीं त्वचा स्पृशामि इति बोधः। प्रत्येकस्य इन्द्रियस्य आत्मत्वस्वीकारे इन्द्रियविषयसन्निकर्षेण ज्ञातस्य विषयस्य इन्द्रियान्तरेण स्मरणं न स्यात्। किञ्च प्रत्येकस्य इन्द्रियस्य आत्मत्वे भिन्नानाम् इन्द्रियाणां स्ववाञ्छितवस्तुग्रहणे युगपत् इच्छायां सत्यां शरीरस्य उन्मथनं संघटेत। इन्द्रियपञ्चकानां मिलितानाम् आत्मत्वे इन्द्रियविशेषस्य नाशे आत्मनः अंशविशेषो नष्टः इत्याकारकोऽनुभूतिः स्यात्। एवं तु न भवति। अतएव
प्रत्येकस्य इन्द्रियस्य मिलितानाम् इन्द्रियाणां वा आत्मत्वं भवितुं नार्हति। एवञ्च इन्द्रियाणाम् आत्मत्वे आत्मगत सुखदुःखादीनां प्रत्यक्षं न स्यात्। इन्द्रियाणाम् अणुत्वात् तद्गत गुणानाम् अप्रत्यक्षत्व प्रसंगात्। मनसः आत्मत्वखण्डनं चक्षुरादीनां चैतन्यं मास्तु मनसस्तु नित्यस्य चैतन्यं स्यात् इति चेत् न। मनसः आत्मत्वे आत्मविशेषगुणानां ज्ञानेच्छादीनां प्रत्यक्षं न स्यात्। गुणप्रत्यक्षं प्रति आश्रयद्रव्यस्य महत्त्वं कारणम् अणुपरिमाणविशिष्टस्य द्रव्यस्य गुणाः अतीन्द्रियाः भवन्ति। मनसश्च अणुत्वात् मनसः आत्मत्वे आत्मगुणानां सुखादीनां प्रत्यक्षं न स्यात्। एवमेव वदति कारिकायां विश्वनाथः, मनोऽपि न तथा ज्ञानाद्यनध्यक्षं तदा भवेत्। इदानीं क्षणिकविज्ञानात्मवादखण्डनं। योगाचारबौद्धसम्प्रदाये आत्मा क्षणिकविज्ञानरूप इति स्वीकृतो विद्यते। प्रवृत्तिविज्ञानम् आलयविज्ञानं च द्विविधं विज्ञानं तन्मते प्रसिद्धं विद्यते। अयं घटः इति सविषयकं विज्ञानं प्रवृत्तिविज्ञानं, निर्विषयकं च विज्ञानम् आलयविज्ञानं। स्वतः प्रकाशरूपत्वात् विज्ञानस्य चेतनत्वं स्वीकुर्वन्ति बौद्धाः। अमुम् एव अभिप्रायं प्रकाशयन्ति बौद्धाः। नन्वस्तु क्षणिकविज्ञानमेवात्मा, तस्य स्वतः प्रकाशरूपत्वात् चेतनत्वं, ज्ञानसुखादिकं तु तस्यैव आकारविशेषः, तस्यापि भावत्वादेव क्षणिकत्वम्। अहं जानामि, अहं सुखी इत्यादि अनेकाकारं विज्ञानमेव ज्ञानसुखाद्याकारेण भासते। अत्रेयं जिज्ञासा भवति यत् विज्ञानस्य क्षणिकत्वात् तदाश्रितसंस्काराणामपि क्षणिकत्वं स्फुटमेव। तर्हि क्षणिकविषयस्य कालान्तरे कथं स्मृतिः इति चेत् न। मृगमदवासनावासितवसन इव पूर्वपूर्वजनितसंस्काराणाम् उत्तरोत्तरविज्ञाने सङ्क्रान्तत्वात् नानुपपत्तिः स्मरणस्य। यथा कस्तूरीगन्धः पटान्तरं पटान्तरसंयुक्ते पटान्तरेपि गच्छति, तथैव पूर्वपूर्वविज्ञानजनितसंस्कारोऽपि विज्ञानान्तरे सङ्क्रमितो भवति। अत्र नैयायिकः बौद्धं पृच्छति, तव विज्ञानं यत्किञ्चित् विषयकं जगद्विषयकं वा विद्यते। यदि जगद्विषयकं विज्ञानं तदा तस्य विज्ञानस्य सर्वज्ञत्वापत्तिः। यदि च यत्किञ्चित् विषयकं विज्ञानं तदा विनिगमनाविर्हः सुसुप्तावपि विषयावभासप्रसङ्गाच्च। क्षणिकशरीरात्मवादनिराकरणम्। इदं मतं बौद्धैकदेशिनां विद्यते। क्षणिकविज्ञानमेव आत्मा इति तेषाम् अभिप्रायः। यदि क्षणिकविज्ञानमेवात्मा तदा तेषु क्षणिकशरीरेषु अनन्तसंस्काराणां कल्पनाप्रयुक्तगौरवं भवति। अतः क्षणिकशरीरापेक्षया अतिरिक्तस्य आत्मनः स्वीकारे लाघवः। इदानीं परात्मानुमानं जीवात्मा परमात्मा च आत्मशब्देन व्यपदिश्येते न्यायवैशेषिकदर्शने। आत्मनो लक्षणञ्च ज्ञानाधिकरणम् आत्मा। ईश्वरस्यापि ज्ञानाधिकरणत्वात् लक्षणमिदं तत्र गच्छति। तत्र ईश्वरस्य ज्ञानं नित्यं, जीवात्मज्ञानं तु अनित्यम्। एतावता ईश्वरस्य विशेषलक्षणं भवति। नित्यज्ञानाधिकरणत्वम् ईश्वरस्य लक्षणं, नित्यचिकीर्षाधिकरणत्वं, नित्यप्रयत्नाधिकरणत्वं च ईश्वरस्य लक्षणम्। आत्मत्वजातिमान् आत्मा इति लक्षणमपि ईश्वरे अनुगतम्। आत्मा वा अरे द्रष्टव्यः, श्रोतव्यः, मन्तव्यो, निदिध्यासितव्यः इत्यादि श्रुतौ आत्मशब्दव्यवहारेण परमात्मनोऽपि आत्मत्वाङ्गीकारात्। स च ईश्वरः सर्वज्ञः, सर्वशक्तिमान्, सर्वव्यापी, नित्यश्च। मुक्तावल्यां श्रीविश्वनाथः परात्मा अनुमेयः इति वदति। यथा प्रवृत्त्याद्यनुमेयोऽयं रथगत्येव सारथिः। अर्थात अयम आत्मा परकीय शरीरे प्रवृत्तिजन्य चेष्टयानुमीयते। अनुमानं यथा
परकीयशरीरं प्रयत्नवत् चेष्टावत्वात् मत्शरीरवत् अत्र यः प्रवृत्त्याश्रयः सचेतनः सिद्धः। अहमिति प्रतीतेः विषयः आत्मा भवति। मनोभिन्न इन्द्रियजन्यप्रत्यक्षाविषयो मानसप्रत्यक्षविषयश्च आत्मा भवति। मनोभिन्नानि यानि चक्षुरादीन्द्रियाणि तज्जन्य प्रत्यक्षलौकिकविषयताशून्यत्वे सति मानसत्वावच्छिन्न निरूपित लौकिकविषयतावान् आत्मा इत्यर्थः। आत्मनि रूपाद्यभावात् चक्षुषा न गृह्यते। चाक्षुषादि प्रत्यक्षे समवाय संबंधेन रूपस्य कारणत्वात् अतएव उक्तं विश्वनाथेन कारिकावल्याम् अहंकारस्याश्रयोऽयं मनोमात्रस्य गोचरः। अर्थात अयम आत्मा अहम इति प्रत्ययस्य बुद्धि, सुखम, दुःखम, इच्छा, द्वेषः, प्रयत्नः, संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः, भावनाख्य संस्कारः, धर्मः, अधर्म इति चतुर्दश गुणानाम् आश्रयः। तदुक्तं कारिकावल्यां बुद्ध्यादि षट्कं, संख्यादि पंचकं भावना तथा धर्माधर्मौ गुणा एते आत्मनः स्युश्चतुर्दश। इदानीम् ईश्वर सद्भावे प्रमाणं। भारतीय दार्शनिक संप्रदाये केचन दार्शनिकाः निरीश्वराः, केचन च सेश्वराः सन्ति। चार्वाकः ईश्वरस्य अस्तित्वं नैव स्वीकरोति। बौद्धाः सर्वज्ञ बुद्धमुनि व्यतिरिक्तम् ईश्वरं नाङ्गीकुर्वन्ति। मीमांसकानां मते कर्म एव फलदाता भवति। न्यायवैशेषिकास्तावत् ईश्वरं स्वीकुर्वन्ति। तत्र प्रत्यक्षं प्रमाणं न भवति। रूपाद्यभावात् ईश्वरस्य चाक्षुष्प्रत्यक्षं नैव सम्भवति, किन्तु अनुमानेन ईश्वरस्य सिद्धिः भवति। तथा हि क्षित्यङ्कुरादिकं सकर्तृकं कार्यत्वात् घटवत् एवमेव उदयनाचार्यः न्यायकुसुमाञ्जलिग्रन्थे बहुविध अनुमानेन ईश्वरं साधयति। यथा कार्यायोजनधृत्यादेः पदात् प्रत्ययतः श्रुतेः वाक्यात् संख्याविशेषाच्च साध्यो विश्वविदव्ययः। श्रुतिप्रमाणमपि ईश्वरानुमानं पोषयति। यः सर्वज्ञः स सर्ववित्। द्यावा भूमि जनयन् देव एको विश्वस्य कर्ता भुवनस्य गोप्ता इत्यादयः आगमाः अपि अनुसन्धेयाः इति मुक्तावल्यां स्पष्टं ग्रन्थकारेण उक्तम्। इदानीं विषयसंग्रहः उपस्थाप्यते। काल दिक् आत्मनः स्वरूपविषये किञ्चित् संक्षिप्य पुनः अत्र उपस्थापयामि। अतीतादिव्यवहारहेतुः कालः इति काललक्षणम्। व्यवहारहेतुत्वमात्रोक्तौ घटादौ अतिव्याप्तिः, अत उक्तम् अतीतादिव्यवहारहेतुः काल इति। स च कालः एकः विभुः नित्यश्च। व्यक्तेर्भेदः इति जातिबाधकस्य सत्वात् कालत्वं न जातिः। एवमेव अस्य उपाधयः अपि सन्ति। कालस्तु एक एव, तथापि उपाधिभेदेन अस्य अनेके भेदाः सन्ति। तथैव दिक्त्वमपि न जातिः व्यक्तेर्भेदस्य जातिबाधकस्य सत्वात्। प्राच्यादिव्यवहारहेतुर्दिक् इति दिशः लक्षणं भवति। अत्रापि काललक्षणवत् व्यवहारहेतुत्वमात्रोक्तौ घटादौ अतिव्याप्तिः, अतः अतीतादिव्यवहारहेतुत्वं लक्षणे निवेश्यम्। आत्मविषये बहुवादाः प्रचलिताः सन्ति। प्रथमं तावत् आत्मनः लक्षणं ज्ञानाधिकरणम् आत्मा इति तर्कसंग्रहकारः अन्नंभट्टः वदति। ज्ञानं समवायसम्बन्धेन आत्मनि तिष्ठति। परमात्मनः प्रत्यक्षं भवति न वा इति जिज्ञासायाम् उदयनाचार्यः वदति, कथञ्चित् परमात्मनः आत्मनश्च
प्रत्यक्षमपि भवति। यद्यपि आत्मनि रूपं नास्ति, चाक्षुष्प्रत्यक्षे रूपस्य कारणत्वात् तत्र रूपाभावात् कथं चाक्षुष्प्रत्यक्षं भवति, किन्तु तथापि न्यायकुसुमाञ्जलिकारः वदति कथञ्चित् आत्मा प्रत्यक्षं भवत्येव। कश्चित् योगी योगबलानुरोधेन पुण्यप्रकर्षेण ईश्वरस्यापि ते प्रत्यक्षं कर्तुं शक्नुवन्ति। एतावता काल दिक् आत्मविषये अद्य व्याख्यानं जातम्। एतद् व्याख्यानं भवद्भिः सावधानेन श्रुतम्, अधिगतं। तदर्थम् अहं हृदयेन धन्यवादं विज्ञापयामि। धन्यवादः।